प्रिय वैष्णवो, श्रीमद भागवत पारायण मूल श्लोक संस्कृत में वर्ष 2000 में मारा घरे रेकॉर्डिंग थयु हतु, ते हवे यूट्यूब चैनल द्वारा आपना लाभार्थे प्रस्तुत करू छू। आ श्रीमद भागवत पारायण नी योजना मथुरा निवासी व्रजमंडलना मृदंग विद्वान श्री वल्लभ वेदांत आचार्य पुष्टि सिद्धांत मर्मग्न पुष्टि भागवत कथाकार गोलोकवासी श्री मनोहरलालजी शास्त्रीजीए एमना शिष्यों ने मुंबई मोकल्या हता। एमा श्रीमद भागवत कथाकार श्री कपिल शास्त्री चतुर्वेदी, श्रीमद भागवत कथाकार श्री धीरेन्द्र शास्त्री चतुर्वेदी, श्रीमद भागवत कथाकार श्री विवेक शास्त्री चतुर्वेदी अने श्रीमद भागवत कथाकार श्री पंकज शास्त्री चतुर्वेदी नो साथ मळ्यो हतो। हवे आ रेकॉर्डिंग आपनी समक्ष यूट्यूब चैनल द्वारा प्रस्तुत करवामां अने संकलन माटे मने शास्त्रीजी श्री मधुरभाई मेहता, श्री अनिल कुमार चतुर्वेदी अने प्रियंकाबेन मकवाणानो साथ मळ्यो छे। अने आ रेकॉर्डिंग करवामां श्री भूपेन्द्रभाई भाटिया अने उमेशभाई मेहतानो साथ मळ्यो छे। राजेश गोरंदास कापड़ियाना जय श्री कृष्ण। एवं परीक्षता धर्मं पार्थः कृष्णेन चोदितः नैच्छद्धन्तुं गुरुसुतं यद्यप्यात्महनं महान् अथोपेत्य स्वशिबिरं गोविन्दप्रियसारथिः न्यवेदयत् तं प्रियायै शोचन्त्या आत्मजान्हतान् तथा हृतं पशुवत्पाशबद्ध मवाङ्मुखं कर्मजुगुप्सितेन निरीक्ष कृष्णापकृतं गुरुः सुतं वामस्वभावा कृपया ननाम च। उवाच चासहन्त्यस्य बन्धनानयनं सति मुच्यतां मुच्यतामेष ब्राह्मणो नितरां गुरुः सरहस्यो धनुर्वेदः सविसर्गोपसंयमः अस्त्रग्रामश्च भवता शिक्षितो यदनुग्रहात् स एष भगवान् द्रोणः प्रजारूपेण वर्तते तस्यात्मनोर्धं पत्न्यास्ते नान्वगाद्वीरसूः कृपी तद्धर्मज्ञो महाभागो भवद्भिर्गौरवं कुलं व्रजिनं नार्हति प्राप्तुं पूज्यं वन्द्यमभीक्ष्णशः मारोदीदस्य जननी गौतमी पतिदेवता यथाहं मृतवत्सारता रोदिम्यश्रुमुखी मुहुः यैः कोपितं ब्रह्मकुलं राजन्यैरजितात्मुभिः तत्कुलं प्रदहत्याशु सानुबन्धं शुचार्पितं। सूत उवाच धर्म्यं न्याय्यं सकरुणं निर्व्यलीकं समं महत् राजा धर्मसुतो राज्ञाः प्रत्यनन्दद्वचो द्विजाः नकुलः सह देवश्च युयुधानो धनञ्जयः भगवान् देवकी पुत्रो ये चान्येयाश्च योषितः तत्राहामर्षितो भीमस्तस्य श्रेयान्वध स्मृतः न भर्तुर्नात्मनश्चार्थे यो हन् सुप्तान् शिशून् वृथा निशम्य भीमगदितं द्रौपद्याश्च चतुर्भुजः आलोक्यवदनं सख्यु हृदमाह हसन्निव। श्रीकृष्ण उवाच ब्रह्मबन्धुर्न हन्तव्य आततायी वधार्हणः मयैवोभयमाम्नातं परिपाहि अनुशासनं कुरु प्रतिश्रुतं सत्यं यत्तत्सान्त्वयता प्रियां प्रियं च भीमसेनस्य पांचाल्या मह्यमेव च। सूत उवाच अर्जुनः सहसा ज्ञाय हरेर्हार्दमथासिना मणिं जहार मूर्धन्यं द्विजस्य सह मूर्धजं विमुच्य रशनाबद्धं बालहत्याहतप्रभं तेजसा मणिना हीनं शिबिरान् निरयापयत् वपनं द्रविणादानं स्थानान् निर्यापणं तथा
एष हि ब्रह्म बंधूनां वधो नान्योस्ति दैहिकः पुत्र शोकातुराः सर्वे पांडवाः सह कृष्णया स्वानां मृतानां यत्कृत्यं चक्रुर्निर्हरणादिकम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कंधे द्रौणिनिग्रहो नाम सप्तमोऽध्यायः। अथाष्टमोऽध्यायः। सूत उवाच अथ ते सम्परीतानां स्वानामुदगमिच्छतां दातुं सकृष्णा गङ्गायां पुरस्कृत्य ययुः स्त्रियः ते निनीयोदकं सर्वे विलप्य च भृशं पुनः आप्लुता हरिपादाब्जो रजः पूतसरिज्जले तत्रासीनं कुरुपतिं धृतराष्ट्रं सहानुजं गांधारीं पुत्रशोकार्तां प्रथां कृष्णाञ्च माधवः सान्त्वयामास मुनिभिर्हतवन्ध्यूंषु चार्पितान् भूतेषु कालस्य गतिं दर्शयन्न प्रतिक्रियां साधयित्वा जातशत्रोः स्वं राज्यं कितवैर्हृतं घातयित्वा सतो राज्ञः कचस्पर्शक्षतायुषः याचयित्वा स्वमेधैस्तं त्रिभिरुत्तमकल्पकैः तदयशः पावनं दीक्षु शतमन्योरिवातनोत् आमन्त्र्य पाण्डुपुत्रांश्च सेनेयोद्धवसंयुतः द्वैपायनादिभिर्प्रैः पूजितैः प्रतिपूजितः गन्तुं कृतमतिर्ब्रह्मन् द्वारकां रथमास्थितः उपलेभेऽभिधावन्तीम् उत्तरां भयविह्वलाम् उत्तरोवाच पाहि पाहि महायोगिन् देवदेव जगत्पते नान्यं त्वदभयं पश्ये यत्र मृत्युः परस्परम् अवेद्रवति मामीशो सरस्तप्ता यशो विभो कामं दहतु मां नाथो मामे गर्भो निपात्यतां। सूत उवाच उपधार्य वचस्तस्य भगवान् भक्तवत्सलः अपाण्डवमिदं कर्तुं द्रोणैरस्त्रमबुध्यत तर्ह्यैवातमुनिश्रेष्ठ पाण्डवाः पञ्चसायकान् आत्मनोभिमुखान् दीप्तान् अलक्ष्यास्त्राण्युपाददुः व्यसनं वीक्ष्य तत्तेषा मनन्यो विषयात्मनां सुदर्शनेन स्वास्त्रेण श्वानां रक्षां व्यधाद्विभुः अन्तस्थः सर्वभूतानाम् आत्मा योगेश्वरो हरिः स्वमायया वृणोद्गर्भं वैराट्याः कुरुतन्तवे यद्यप्यस्त्रं ब्रह्मशिरस्त्वमुखं चाप्रतिक्रियं वैष्णवं तेज आसाध्यो समसाम्यद्भृगुद्वहो मामं स्थाहेत दाश्चर्यं सर्वाश्चर्यमयेच्युते य इदं मायया देव्या स्रजत्यवतिहन्त्यजः ब्रह्म तेजो विनिर्मुक्तैरात्मजैः सह कृष्णया प्रयाणाभिमुखं कृष्णो मिदमाहु प्रथा सति। कुन्त्युवाच नमस्ये पुरुषं त्वाद्य मीश्वरं प्रकृतिः परम् अलक्ष्यं सर्वभूतानां अन्तर्बहिरवस्थितं मायाजवनिकाच्छन्नो मज्ञाधोक्षजमव्ययं न लक्ष्यसे मूढदृशा नटो नाट्यधरो यथा तथा परमहंसानां मुनीनाम् अमलात्मनां भक्तियोगविधानार्थं कथं पश्येमहि स्त्रियः कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय
गोविंदाय नमो नमः। नमः पंकज नाभाय, नमः पंकज मालिनी, नमः पंकज नेत्राय, नमस्ते पंकजांघ्रये। यथा हृषीकेश खलेन देवकी कंसेन रोद्धाति चिरं सुचार्पिता विमोचिताहं च सहात्मजा विभो त्वयैव नाथेन मुहुर्विपद्गणात् विषान्महाग्निः पुरुषाददर्शनात् असत्सभाया वनवासकृच्छ्रतः मृधे मृधे नेकमहारथास्त्रतो द्रोण्यस्ततश्चास्मु हरिभिरक्षिताः विपदः सन्तु नः सस्वत् तत्र तत्र जगद्गुरो भवतो दर्शनं यस्याद् अपुनर्भवदर्शनं जन्मैश्वर्यसुतश्रीभिरेधमानमधपुमान् नैवार्हत्यभिधातुं वै त्वां किञ्चन गोचरं नमो किञ्चन वित्ताय निवृत्तौ गुणवृत्तये आत्मा रामाय शान्ताय कैवल्योपतये नमः। मन्ये त्वां कालमीशानो मनादिनिधनं विभुं समं चरन्तं सर्वत्र भूतानां यन्मिथः कलिः न वेद कश्चेद् भगवंश्चिकीर्षितं तवेह मानस्य नृणां विडम्बनम् न यस्य कश्चिद्दयतोऽस्ति कर्हि चेद् द्वैष्यस्य यस्मिन् विषमामतिर्नृणां जन्म कर्म च विश्वात्मन् न यस्या कर्तुरात्मनः तिर्यं नृशसु यादस्सु तदत्यन्तविडम्बनम् गोप्या ददे त्वयि कृता गसिदामु तावत् याते दशाश्रुकलिलाञ्जनसम्भ्रमाख्यं वक्त्रं न्यनीयभयभावनया स्थितस्य सा मां विमोहयपि भीरपि यद्विभेति केचिदाहुर्जं जातं पुण्यश्लोकस्य कीर्तये यदोः प्रियस्यान्भवाये मलयस्येव चन्दनम् अपरे वसुदेवस्य देवक्यां याचितोऽभ्यगात् अजस्त्वमस्य क्षेमाय बधाय च सुरद्विषां भारावतारणायान्ये भवो नाव इवो दधौ सीदन्त्या भूरिभारेण जातो ह्यात्मभुवार्थितः भवेस्मिन् क्लिश्यमानानाम् अविद्याकामकर्मभिः श्रवणस्मरणार्हाणि करिष्यन्यति केचन शृण्वन्ति गायन्ति गृणन्ति भीक्ष्णशः स्मरन्ति नन्दन्ति तवेहितं जनाः त एव पश्यन्त्यचिरेण तावकम् भवप्रबाहो परमं पदाम्बुजम् अप्यद्यनस्त्वं स्वकृते हितप्रभो जिहाससे स्वेष्वृहृदोऽनुजीविनः येषां न चान्यद्भवतः पदाम्बुजात् परायणं राजसुयोचितां हशां के वयं नामरूपाभ्यां यदुभिः सह पाण्डवाः भवतो दर्शनं यर्हि ऋषिकाणामिवेशितोः नेयं शोभिष्यते तत्र यथेदानीं गदाधरो त्वत्पदैरङ्किता भाति स्वलक्षणविलक्षितैः इमे जनपदाः स्वृद्धाः सुवक्कौषधवीरुधः वनार्दिनद्युदन्वन्तो ह्येधन्ते तव वीक्षितैः अथ विश्वेश विश्वात्मन् विश्वमूर्तेष्वकेषु मे स्नेहपाशमिमं छिन्धि दृढं पाण्डुषु वृष्णशु
त्वयिमेनन्य विषया मतिर्मधुपते सकृत् रतिमुद्वहता दद्धा गंगे बौहमुदन्वती। श्री कृष्ण कृष्ण सख वृष्ण सभावनिध्रो राजन्यवंशदहनानपवर्गवीर्यो गोविंद गोद्विजसुरार्थिहरावतारो योगेश्वराखिल गुरो भगवन्नमस्ते। सूत उवाच प्रथयेत्थं कल्पदैः परिणूताखिलोदयः मन्दं जहास वैकुण्ठो मोहयन्निव मायया। ताम्बाढ्यमित्युपामन्त्र्य प्रवेश्यो गजसाभयं श्रियस्य स्वपुरं यास्यन् प्रेम्णा राज्ञा निवारितः व्यासाध्यैरीश्वरेहाज्ञैः कृष्णेनाद्भुतकर्मणां प्रबोधितोपीतिहासैर्नाबोध्यत सुचार्पितः। आहुराजा धर्मसुतश्चिन्तयन् सुहृदाम्बधम् प्राकृतेनात्मना विप्राः स्नेहमोहवशं गतः। अहो मे पश्यता ज्ञानं हृदिरूढं दुरात्मनः पारक्यस्यैव देहस्य वह्यो मे क्षौढिर्हताः। बालद्विजसुहृन्मित्रो पितृभ्रातृगुरोद्रहा नमेष्यान्निर्यान्मोक्षो यपि वर्षायुतायुतैः। नैनोराघ्यः प्रजा भर्तुर्धर्मयुद्धे वधो दिशाम् इति मे न तु बोधाय कल्पते शासनं वचः। स्त्रीणां मद्धत बन्धूनां द्रोहो योऽसा विहोत्थितः कर्मभिर्ग्रहमेधीयैर्नाहं कल्पो व्यपोहितुम्। यथा पङ्केन पङ्काम्भः सुरया वा सुराकृतम् भूतहत्यां तथैवैकां न यज्ञैर्माष्टुमर्हति। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे कुन्तीस्तुतिर्युधिष्ठिरानुतापो नाम अष्टमोऽध्यायः। अथ नवमोऽध्यायः। सूत उवाच इति भीतः प्रजाद्रोहात् सर्वधर्मविवित्सया ततो विनशनं प्रागाद् यत्र देवव्रतोपतत् तदा ते भ्रातरः सर्वे सदश्वैः स्वर्णभूषितैः अन्वगच्छन् रथैर्विप्रा व्यासधौम्यादयस्तथा। भगवानपि विप्रर्षे रथेन स धनञ्जयः सतैर्व्यरोचत् नृपः कुबेर इव गृह्यकैः। दृष्ट्वा निपतितं भूमौ दिवश्च्युतमिवामरं प्रणेमुः पाण्डवा भीष्मं सानुगाः सहचक्रिणा। तत्र ब्रह्मर्षयः सर्वे देवर्षयश्च सत्तम राजर्षयश्च तत्रासन् द्रष्टुं भरतपुङ्गवम्। पर्वतो नारदो धौम्यो भगवान् बादरायणः बृहदश्वो भरद्वाजः सशिष्यो रेणुकासुतः वसिष्ठ इन्द्रप्रमदस्त्रितो गृत्समदोषितः कक्षीवान् गौतमोत्रिश्च कौशिकोऽथ सुदर्शनः अन्ये च मुनयो ब्रह्मन् ब्रह्मरातादयो मलाः शिष्यैरुपेता आजग्मुः कश्यपाङ्गिरसादयः तान् समेतान् महाभागानुपलभ्य वसूत्तमः। पूजयामास धर्मज्ञो देशकालविभागवेत् कृष्णं च तत्प्रभावज्ञ आसीनं जगदीश्वरं हृदिस्थं पूजयामास माययोपात्तविग्रहम्। पाण्डुपुत्रानुपासीनान् प्रश्रयप्रेमसङ्गतान् अभ्याचष्टानुरागाश्रैरन्धीभूतेन चक्षुषा अहो कष्टमहोऽन्याय्यं
यद्यूयं धर्मनन्दनाः जीवितुं नार्हतः क्लिष्टं विप्रधर्माच्युताश्रयाः संस्थिते तीरथे पाण्डौ प्रथा बालप्रजावधूः युष्मत्कृते बहून् क्लेशान् प्राप्ता तोकुवती मुहुः सर्वं कालकृतं मन्ये भवतां च यदप्रियम् सपालो यद्वशे लोको वायोरिव घनावलिः यत्र धर्मसुतो राजा गदापाणिर्व्रकोदरः कृष्णो स्त्रीगाण्डिवं चापं सुहृत्कृष्णस्ततो विपत् न हि यस्य कर्हिचिद्राजन् पुमान् वेदो विधित्सितं यद्विजिज्ञासया युक्ता मुह्यन्ति कवयोपिः तस्मादिदं दैवतन्त्रं व्यवस्य भरतर्षभ तस्यानुविहितो नाथा नाथ पाहि प्रजाः प्रभो एष वै भगवान् साक्षादाद्यो नारायणः पुमान् मोहयन्मायया लोकं गूढश्चरति वृष्णिषु अस्यानुभावं भगवान् वेदगुह्यतमं शिवः देवर्षिर्नारदः साक्षात् भगवान् कपिलो नृप यं मन्यसे मातुलेयं प्रियं मित्रं सुहृत्तमम् अकरोः सचिवं दूतं सौहृदादथ सारथिं सर्वात्मनः समदृशो हि यद्वयस्यानहं कृतेः तत्कृतं मतिवैषम्यं निरवद्यस्य न क्वचेत् तथाप्येकान्तभक्तेषु पश्य भूपानुकम्पितं यन्मे सोंस्त्यजतः साक्षात् कृष्णो दर्शनमागतः भक्त्यावेश्य मनो यस्मिन् वाचा यन्नाम कीर्तयन् त्यजन् कलेवरं योगी मुच्यते कामकर्मभिः स देवदेवो भगवान् प्रतीक्षताम् कलेवरं यावदिदं हि नोम्यहम् प्रसन्नः सारुणलोचनोल्लसन् मुखाम्बुजो ध्यानपथश्चतुर्भुजः सूत उवाच युधिष्ठिरस्तदा कर्ण्यो शयानं शरपञ्जरे अपृच्छद्विविधान् धर्मान् ऋषीणां चानुशृण्वताम् पुरुषस्वभावविहितान् यथा वर्णं यथाश्रमं वैराग्यरागोपाधिभ्या मामनातोभयलक्षणान् दानधर्मान् राजधर्मान् मोक्षधर्मान् विभागशः स्त्रीधर्मान् भगवद्धर्मान् समासव्यासयोगतः धर्मार्थकाममोक्षांश्च सहोपायान् यथा मुने नानाख्यानेतिहासेषु वर्णयामास तत्त्ववेत् धर्मं प्रवदतस्तस्य सकालः प्रत्युपस्थितः यो योगिनश्छन्दमृत्योर्वाञ्छितस्तूत्तरायणः तदोपसंहृत्य गिरः सहस्रणीर्विमुक्तसङ्गं मन आदिपूरुषे कृष्णे लसत्पीतपटे चतुर्भुजे पुरस्थिते मीलितदृग्व्यधारयत् विशुद्धया धारणया हताशुभः तदीक्षयैवाशुगतायुधव्यथः निवृत्त सर्वेन्द्रियवृत्तिविभ्रमः तुष्टावजन्यं विसृजन् जनार्दनम् श्रीभीष्म उवाच इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभूम्नि स्वसुखमुपगते क्वचिद्विहर्तुं प्रकृतिमुपेयुषि यद्भवप्रवाह त्रिभुवनकमनं तमालवर्णं
रवि कर गौर वरांबरम दधाने। बपुरलक कुलावृतान नाब्जम विजय सखे रतिरस्तु मेन वद्या। युधि तुरग रजो विधूम्रविश्व कचलुलित श्रम वार्यलंकृतास्ये। मम निशित सरैर्विवेद्यमान त्वचि विल सत्कवचे स्तु कृष्ण आत्मा। सपदि सखी वचो निशम्य मध्ये निज परयोर्बलयोरथं निवेश्य। स्थितवते पर सैनिकायुरक्षणा हृतवते पार्थ सखेरतिर्ममास्तु। व्यवहित प्रीतना मुखं निरीक्ष स्वजन वधाद् विमुखस्य दोष बोध्या। उमति महरदात्म विद्ययायस् चरण रतिः परमस्य तस्य मेस्तु। स्वनिगममपहाय मत् प्रतिज्ञामृतमधिकर्तुमवप् प्लुतो रथस्थः। धृतरथ चरणो व्ययाचलद्गुर् हरिरिव हन्तुमिवं गतोत्तरीयः। शीतविशिखः तु विशीर्णदंशः क्षतज परिप्लुत आततायिनो मे। प्रसवमभिससार मद्वदार्थम् स भवतु मे भगवान् गतिर्मुकुन्दः। विजयरथ कुटुम्ब आत्तोत्रे धृतहय रश्मिनि तच्छ्रिये क्षणीये। भगवते रतिरस्तु मे यमिह निरीक्ष हतागतः सरूपम्। ललित गति विलास वल्गुहास प्रणय निरीक्षण कल्पितो रुमानाः। कृतमनुकृतवात्य उन्मदान्धः प्रकृतिमगन् किल यस्य गोपवध्वः। मुनिगण नृपवर्य सङ्कुलेन्तः सदसि युधिष्ठिर राजसूय ईशाम्। अर्हणमुपपेद ईक्षणीयो मम दृश्य गोचर एष आविरात्मा। तमिममहमजं शरीरभाजां हृदि हृदिधिष्ठितमात्मकल्पितानां। प्रतिदृशमेव नैकधार्कमेकं समधिगतोऽस्मि विधूतभेदमोह। सूत उवाच कृष्ण एवं भगवती मनोवाग्दृष्टिवृत्तिभिः आत्मन्यात्मानमावेश्य सोऽन्तःश्वास उपारमत् सम्पद्यमानमाज्ञाय भीष्मं ब्रह्मणि निष्कले सर्वे बभूवुस्ते तूष्णीं वयांसीवदिनात्यये। तत्र दुन्दुभयो नेदुर् देवमानववादिताः शशंसुः साधवो राज्ञां खात्पेतुः पुष्पवृष्टयः। तस्य निर्हरणादीनि सम्परीतस्य भार्गव युधिष्ठिरः कारयित्वा मुहूर्तं दुःखितोऽभवत्। तुष्टुवुर्मुनयो हृष्टाः कृष्णं तद्गुह्यनामभिः। ततस्ते कृष्णहृदयाः स्वाश्रमान् प्रययुः पुनः। ततो युधिष्ठिरो गत्वा सह कृष्णो गजाभयं पितरं सान्त्वयामास गान्धारीं च तपस्विनीं।
पित्रा चानुमतो राजा वासुदेवानुमोदितः चकार राज्यं धर्मेण पितृपैतामहं विभुः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे युधिष्ठिरराज्यप्रलम्भो नाम नवमोऽध्यायः। दशमोऽध्यायः। शौनक उवाच हत्वा स्वरिक्थस्प्रद आततायिनो युधिष्ठिरो धर्मभृतां वरिष्ठः सहानुजै प्रत्यवरुद्धभोजनः कथं प्रवृत्तः किं कारशीत्ततः। सूत उवाच वंशं कुरुर्वंशदवाग्निनिर्हृतं संरोहयित्वा भवभावनो हरिः निवेशयित्वा निजराज्य ईश्वरो युधिष्ठिरं प्रीतमनाववूवः। निशम्य भीष्मोक्तमथाच्युतोक्तं प्रवृत्तविज्ञानविदूतविभ्रमः ससास गामिन्द्र इवाजिताश्रयः परिद्युपान्ता मनुजानुवर्तितः। कामं बवर्ष पर्जन्यः सर्वकामदुगामही शिशिचुष्म व्रजान्गावः पयसूधस्वतीर्मुदा नद्यः समुद्रा गिरयः सवनस्पतिवीरुदः। फलन्त्यो सदयः सर्वा काममन्व्रतुतस्य वै नादयो व्याधयक्लेशा दैवभूतात्महेतवः। अजातशत्रावभवन् जन्तूनां राज्ञकर्हिचित् उषित्वा हस्तिनपुरे मासान् कतिपयान् हरिः। सुहृदां च विशोकाय स्वस्य प्रियकाम्यया आमन्त्र्य चाभ्यनुज्ञातः परिषज्या विवाद्यतम् आरुरोह रथं कैश्चित् परिष्वक्तो विवादितः। सुभद्रा द्रौपदी कुन्ती विराटतनया तथा गान्धारी धृतराष्ट्रस्य युयुः स्वर्गौ तमोयमौ वृकोदरस्य धौम्यस्य स्त्रियो मस्य सुतादयः। न शेहिरे विमुह्यन्तो विरहं शार्ङ्गधन्वनः सत्सङ्गान्मुक्तदुःसङ्गो हातुं नो सहते बुधः। कीर्त्यमानं यशो यस्य सकृदाकण्यरोचनं तस्मिन्यस्तदियप्पार्थः स हिरन्विरहं कथम्। दर्शनस्पर्शसंलाप शयनासनभोजनैः सर्वे ते निमिषैरक्षैः तमनुद्रुतचेतसः। वीक्षन्तः स्नेहसम्बद्धा विचेलुस्तत्र तत्र न्यरुन्धन्नुद्गलद्वाष्प मोत्कण्ठ्याद्देव कीषुते निर्यात्यगारान्नुभद्रम्। इति श्याद्बान्धवस्त्रियः मृदङ्गशङ्खवीर्यश्च वीणापळवगोमुखाः धुन्दुर्यानकघण्टाध्या नेदुः दुन्दुभयस्तथा प्राशादशिखरारूढः कुरुणार्योदिदृक्षया बभृशुः कुसुमयि कृष्णं प्रेमव्रीडास्मितिक्षणः। सितातपत्रं जग्राह मुक्तादामविभूषितम् रत्नदण्डं गुडाकेशः प्रियः प्रियतमस्यः। उद्धवः सात्यकस्यैव व्यजने परमाद्भुते विकीर्यमाणः कुसुमयि रेजे मदुपतिपथि। अश्रूयन्तासि सह सत्यास्तत्र तत्र द्वेरिताः नानरूपानुरूपाश्च निर्गुणश्च गुणात्मनः। अन्योन्यमासीत् सञ्जल्प उत्तमश्लोकचेतसां
कौरवींदपस्त्रीणां सर्वश्रुतिमनोहरः सवैकिलायं पुरुषः पुरातनो य एक आसीद विशेष आत्मनि अग्रेगुणेभ्यो जगदात्मनीश्वरि निमीलितान्मन्निसुप्तशक्तिषु स एव भूयो निजवीर्यचोदितां स्वजीवमायां प्रकृतिं सिसृक्षतीं अनामरूपात्मनिरूपनामनि विदिशमानोऽनुशसारशास्त्रकृत् स वा अयं यत्पदमत्र सूरयो जितेन्द्रियानिर्जितमातरिस्वनः पश्यन्ति भक्त्युत्कलितामलात्मना नन्वेष सत्त्वं परिमाष्टुमर्हति स वा अयं शक्यनुगीतसत्कथो वेदेषु गुह्येषु च गुह्यवादिभिः य एक ईशो जगदात्मलीलया सृजत्यवत्यत्तेन तत्र सज्जते यदा ये धर्मेण तमो धियो नृपा जीवन्ति तत्रै सहि सत्त्वतः किल दत्ते भगं सत्यमृतं दयां यशो भवाय रूपाणि ददत् युगे युगे अहो अलं श्लाघ्यतमं यदुकुलम् अहो अलं पुण्यतमं मधुर्वनं यदेश पुंसां ऋषभश्रियपतिः स्वजन्मना चङ्क्रमणेन चाञ्चति अहोवतस्वर्यशसस्तिरस्करी कुशस्थली पुण्ययशस्करी भुवः पश्यन्ति नित्यं यदनुग्रहीषितं स्मितावलोकं स्वपतिं स्मयत्प्रजाः नूनं वृतस्नानहुतादिनीश्वरः समर्चितो ह्यश्च गृहीतपाणिभिः पिबन्ति या शक्यधरामृतं मुहुर्वृजस्त्रियः सम्मुहुर्यदाशया या वीर्यशुल्केन हृता स्वयंवरे प्रमत्य चैद्यप्रमुखानि सुस्मिणः प्रद्युम्न शाम्बाम्बुश्रुतादयो परा याश्चारिता भौमवदे सहस्रशः एतः परं स्त्रीत्वमपास्तपीशलं निरस्तशौचं बत साधु कुर्वति यासां ग्रहात् पुष्करलोचनपतिर्न जात्वपैत्या रतिभिर्हृदि स्पृशन् एवंविदा गदन्तीनां स गिरःपुरयोषितां निरीक्षणेनाभिनन्दन् सस्मितेन ययौ हरिः अजातशत्रुः प्रतनं गोपीथाय मदुद्दिशः परेभ्यः सङ्केतस्नेयात् प्रायुङ्क्तचतुरङ्गिणीम् अथ दूरागतान् शौरिः कौरवान् विरहातुरान् संनिवर्त्य दृढं स्निग्धान् प्रायः स्वनगरीं प्रियैः कुरुजाङ्गलपाञ्चालान् शूरसेनान् सयामुनान् ब्रह्मावर्तं कुरुक्षेत्रं मश्यान् सारस्वतानथ मरुधन्ममतिक्रम्य सौवीराभिरयुपरान् आनर्तान् भार्गवोपागान् श्रान्तवाहो मनाग्विभुः तत्र तत्र तत्तत्र्यैर्हरिः प्रत्युद्यतार्हणः सायं भेजेदि सम्पश्यात् गविष्टो गां गतस्तदा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्दे नैमिषीयोपाख्याने श्रीकृष्णद्वारकागमनं नाम दशमोऽध्यायः। अथैकादशोऽध्यायः। सूत उवाच आनरतांस उपब्रज्य श्रद्धाञ्जनपदांसकान् दधमौदरवरं तेषां विषादं शमयन्निव स उच्च काशीधवलोदरोदरो प्युरुक्रमस्याधरशोणशोणिमा दाधमायमानः करकञ्जसम्पुटे यथाब्जखण्डे खलहंस उत्सनः तमुपसृत्य निनदं जगद्भयभयावहं प्रत्युद्ययुः प्रजाः सर्वा भर्तृदर्शनलालसाः तत्रोपनीतबलयो रविर्दीपमिवादृताः आत्मारामं पूर्णकामं निजलाभेन नित्यदा
प्रत्युत्फुल्ल मुखः प्रोचुर हर्ष गदगदया गिरा पितरं सर्वसुहृद भवितारुमिवार्भकाः नता स्मते नाथ सदाङ्घ्रि पङ्कजं वीरिञ्च वैरिञ्च सुरेन्द्र वन्दितं परायणं क्षेममिहेच्छतां परं न यत्र कालः प्रभवेत् परप्रभु भवाय नस्त्वं भव विश्वभावन त्वमेव माताथ सुहृत्पतिः पिता त्वं सद्गुरुर्नः परमं च दैवतं यस्यानुवृत्त्या क्रतिनो बभूविम अहो सनाथ भवता स्म यद्वयं त्रैविष्टपानामपि दूरदर्शनम् प्रेमस्मितस्निग्धनिरीक्षणाननं पश्येम रूपं तव सर्वसौभगं जर्यम्बुजाक्षापससारभो भवान् कुरून्मदून्वाथ सुहृद्दृक्षया तत्राब्दकोटिप्रतिमः क्षणो भवेत् रविं विनाक्ष्णोरिव नस्तवाच्युत इति नोदीरिता वाचः प्रजानां भक्तवत्सलः श्रणवानोऽनुग्रहं दृष्ट्या वितनवन् प्राविशत्पुनीं मधुभोजदशारहारः ककुरान्धकवृष्णिभिः आत्मतुल्यवलैर्गुप्तां नागैर्भोगवतीमिव सर्वतुर्सर्वविभव पुण्यवृक्षलताश्रमैः उद्यानोपवनारामैर्व्रतपद्माकरश्रियं गोपुरद्वारमार्गेषु कृतकौतुकतोरणां चित्रध्वजपताकाग्रैरन्तः प्रतिहतातपाम् सम्मार्जित महामार्ग रथ्यापणकचत्वरां सिक्तां गन्धजलैरुक्तां फलपुष्पाक्षताङ्कुरैः द्वारि द्वारि ग्रहाणां च दध्यक्षतफलेक्षुभिः अलङ्कृतां पूर्णकुम्भैर्बलिभिर्धूपदीपकैः निशम्य प्रेष्टमायान्तं वसुदेवो महामनाः अग्रूरश्चोग्रसेनश्च रामश्चाद्भुतविक्रमः प्रद्युम्नाश्चारुदेष्णश्च साम्बोजाम्बवतीसुतः प्रहर्षवेगोच्छतिश शयनाशनभोजनाः वारलेन्द्रं पुरस्कृत्य ब्राह्मणैः सुमङ्गलैः शङ्कतूरनिनादेन ब्रह्मघोषेण चादृतः प्रत्यजगमुहूर्तैर्हृष्टा प्रणयागतसाध्वसाः वारमुख्याश्च शतशो यानैस्तद्दर्शनोत्सुकाः लसत्कुण्डलनिर्भात कपोलवदनश्रियः नटनर्तकगन्धर्वः सूतमागदवन्दिनः गायन्ति चोत्तमश्लोक चरितान्यद्भुतानि च भगवांस्तत्र बन्धूनां पौराणामनुवर्तिनां यथा विध्युपसङ्गम्य सर्वेषां मानमादधे प्रभाविवादनाश्लेष करस्पर्शस्मितीक्षणैः आश्वास्य चास्वपाकेभ्यो वरैश्चाभिमतैर्विभुः स्वयं च गुरुभिर्विप्रैः सदारैस्थिविरैरपि आशीभिर्युज्यमानोऽन्यैर्बन्धिभिश्चाविशत्पुरं राजमार्गं गते कृष्णे द्वारकाया कुलस्त्रियः हर्माण्यारुरुहुर्विप्र तदीक्षणमहोत्सवाः नित्यं निरीक्षमाणानां यदपि द्वारकौकसां नैव तृप्यन्ति हि दृशः श्रियो धामाङ्गमच्युतं श्रियो निवासो यस्योरः पानमपात्रं मुखं दृशां बाहवो लोकपालानां सारङ्गाणां पदाम्बुजम् सेतात् पत्रव्यजनैरुपस्कृतः प्रसूनवर्षैरविवर्षितः पथिः पिशङ्गवासावनमालया बभौ घनो यथार्कोडुपचापवैद्युतैः प्रविष्टस्तु गृहं पितृपरिस्वक्तः स्वमातृभिः भवन्दे शिरसा सप्त देवकी प्रमुखा मुदा तः पुत्रमङ्कमारोप्य स्नेहस्नुतपयोधरा हर्षविह्वलितात्मानः शिशुचुर्नेत्रजैर्जलै अथा विशत्स्वभवनं सर्वकाममनुत्तमं प्रासादायत्र पत्नीनां सहस्राणि च षोडश पत्न्यः पतिं प्रोष्य गृहानुपागतं विलोक्य सञ्जातमनो महोत्सवः उत्तस्फुरारात् सहसा सनाशयात् साकं व्रतैर्व्रीडितलोचनाननः तमात्मजैर्दृष्टिभिरन्तरात्मना
दुरंत भावः परिरेभिरे पतिं निरुद्धमप्याश्रुवदम्बुनेत्रयोर्विलज्जतीनां भृगुवर्यवैक्लवात् यद्यप्यसौ पार्श्वगतो रहो गतः तथापि तस्याङ्घ्रियुगं नवं नवं पदे पदे काविरमेत तत्पदात् चलापि यच्छ्रीर्न जहाति कर्हि चेत् एवं नृपाणां क्षितिभारजन्मना मक्षौहिणीभिः परिवृत्ततेजसां विधाय वैरं स्वसनो यथा नलं मिथोवधेनो परतो निरायुधः स एष नरलोकेऽस्मिन्नवतीर्णः स्वमायया रेमे स्त्रीरत्नकूटस्थो भगवान् प्राकृतो यथा उद्दाम भावपिशुना मलवलगुहास व्रीडावलोक निहतो मदनोपियासां सम्मुह्य चापमजहात् प्रमदोत्तमास्ता यस्येन्द्रियं विमथितुं कुहकैर्न शीकुः तमयं मन्यते लोको ह्यसङ्गमपि सङ्गिनम् आत्मौपम्येन मनुजं व्याप्रणवानं यतो बुधः एतदीशनमीशस्य प्रकृतिस्थोऽपि तद्गुणैः न युज्यते सदात्मस्थैर्यथा बुद्धिस्तदाश्रया तं मे निरेबलामूढः स्त्रैणं चानुवृतं रहः अप्रमाणविदो भर्तुरीश्वरं मतयो यथा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने श्रीकृष्णद्वारका प्रवेशो नाम एकादशोऽध्यायः। अथ द्वादशोऽध्यायः। शौनक उवाच अश्वत्थाम्नोपसृष्टेन ब्रह्मशीर्ष्णोरुतेजसा उत्तराया हतो गर्व ईशेना जीवितः पुनः तस्य जन्म महाबुद्धिः कर्माणि च महात्मनः निधनं च यथैवासीत् सप्रीत्य गतवान् यथा तदिदं श्रोतुमिच्छामो गदितुं यदि मन्यसे रोहिणश्रद्धदानानां यस्य ज्ञानमदच्छुकः। सूत उवाच अपि प्लद्धर्मराजः पितृवदन्ययन् प्रजाः निःस्पृहः सर्वकामेभ्यः कृष्णपादब्जसेवया सम्पदः कृतवो लोका महिषी भ्रातरो मही जम्बूद्वीपाधिपत्यं च यशस्य त्रिदिवं गतं किं ते कामः स्वरस्पार्हा मुकुन्द मनुषोद्विजाः अधिजर्हुर्मुदं राज्ञः छदितस्य यथेतरे मातुर्गर्वगतो वीरः स तदा भृगुनन्दन ददर्शपुरुषं कञ्चित् दह्यमानुस्ततेजसा अङ्गुष्ठमात्रममलं स्वरत्पुरटमौलिनम् अपि च दर्शनं श्यामं तडिद्वा सहसमच्युतं श्रीमद्दीर्घचतुर्वाहुं तप्तकाञ्चनकुण्डलं छतजाक्षं गदापाणि मात्मनः सर्वतोदिशम् परिभ्रमन्तमुल्काभां भ्रामयन्तं गदाम्बुः अस्ततेजः स्वगदया निहारमिव गोपतिः विदमन्तं सन्निकर्षे पर्यैक्षतक इत्यशौ विदूय तदमीयात्मा भगवान् धर्मगुब्बिभुः मिसतो दशमासस्य तत्रैवान्तर्ददे हरिः ततः सर्वगुणोदर्के सानुकूलग्रहोदये यज्ञे वंशधरः पाण्डुर्भूयः पाण्डुर्वौजसा तश प्रीतमना राजा विप्रैर्धौर्मिकृपादिभिः जातकं कारयामास वाचयित्वा च मङ्गलं हिरण्यं गां महीं ग्रामान् हस्त्यस्वान्निपतिर्वरान् राधास्वर्णं च विप्रेभ्यः प्रजातीर्थेष्वतीर्थवित् तमूचुर्ब्राह्मणस्तुष्टा राजानं प्रश्रयान्वितम् ईश ह्यस्मिन् प्रजातन्तौ पुरूणां पौरवर्षभ
दैवेन प्रतिघातेन शुक्लके संस्थामुपेयुषी रातोवोनुग्रहार्थाय विष्णुना प्रवविष्णुना तस्मां नाम्नां विष्णुरात इति लोके बृहत्स्रवाः भविष्यति न संदेहो महाभागवतो महान् युधिष्ठिर उवाच अप्येष वंशान् राजर्षीन् पुण्यश्लोकान् महात्मनः अनुवर्तिता सिद्ध्यससा साधुवादेन सत्तमाः ब्राह्मणा ऊचुः पार्थप्रजाविता साक्षात् ईक्ष्वाकुरेव मानवः ब्रह्मण्यः सत्यसन्दस्य रामो दासरथिर्यथा एष दाता शरण्यस्य यथा यौषी नरस्विभिः यशो वितनिता स्वानम् दोष्यन्तीरिव यज्वनां धन्विनामग्रणीरेष तुल्यश्चार्युनयोर्द्वयोः हुतास इव दुर्दर्शः समुद्र इव दुस्तरः मृगेन्द्र इव विक्रान्तो निषेव्यो हिमवानिव तितिक्षुर्वसुदेवासौ सहिष्णु पितराविव पितामह शमसाम्ये प्रसादी गिरिसोपमः आश्रयः सर्वभूतानां यथा देवो रमाश्रयः सर्वसद्गुणमाहात्म्ये एष कृष्णमनुव्रतः रन्ति देव इवोदारो ययातिरिव धार्मिकः धृत्यावलिसमः कृष्णे प्रह्लाद इव सद्ग्रह आहर्तैषो स्वमेदानां वृद्धानां पर्युपाशकः राजर्षीणां जनयिता शास्ता चोत्पथगामिनां निग्रहीता कलेरेश भुवो धर्मस्य कारणात् तक्षकादात्मनो मृत्युं द्विजपुत्रोपसर्जितात् प्रपश्यत उपसृत्य मुक्तसङ्गः पदं हरिः जिज्ञासितात्मयात्थात्म्यो मुनिर्व्याससुतादशौ हित्वेदं नृपगङ्गायां यास्यतिद्धा कुतो वयम् इति राज्ञ उपादिश्य विप्राजातककोविदाः लब्धापचतयः सर्वे प्रतिजग्मूष्वकान् गृहान् सैषे लोके विख्यातः परीक्षेदिति यत्प्रभुः गर्वे दृष्टमनुध्यायन् परीक्षेत नरेष्वः स राजपुत्रो वबृदे आसु शुक्ल इवोडुपः आपूर्यमाणः पितृभिः काष्ठाभिरिव सोन्महं यक्ष्यमाणोऽश्वमेधेन ज्ञातिद्रोहजिहासया राजा लब्धधनोदद्या वन्यत्र करदण्डयोः तदभिप्रीतमालक्ष्य भ्रातरुच्युतचोदिताः धनं प्रहीणमाजर्हु हृदीच्यां दिशभूरिशः तेन संभृतसंभारो धर्मपुत्रो युधिष्ठिरः वाजिमेदैस्तभिर्वीतो यज्ञै समयजद्धरिम् आहूतो भगवान् राज्ञा याजयित्वा द्विजै नृपम् उवाश कतिचिन्मासान् शुरिदां प्रियकाम्यया ततो राज्ञाव्यनुज्ञातः कृष्णया सह बन्धुभिः ययौ द्वारवतीं ब्रह्मन् सार्जुनो यदुभिर्वृतः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्दे नैमिषीयोपाख्याने परिच्छिद्जन्माद्युत्कर्षो नाम द्वादशोऽध्यायः। अथ त्रयोदशोऽध्यायः। सूत उवाच विदुरस्तीर्थयात्रायां मैत्रेयादात्मनोगतिं ज्ञात्वा गाधस्तिनपुरं तया वाप्तविवित्सितः यावतः कृतवान् प्रश्नान् क्षत्ताकौशारवागृतः जातैकभक्तिर्गोविन्दे तेभ्यश्चोपररामः तं बन्धुमागतं दृष्ट्वा धर्मपुत्रः सहानुजः धृतराष्ट्रो युयुत्सुश्च सूतः शारदवतः प्रथा
गांधारी द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपी अन्याश्च जामयः पाण्डुर्ज्ञातयः ससुता स्त्रियः प्रत्यजगमुः प्रहर्षेण प्राणं तनव एवागतम् अभिसंगम्य विदवत् परिस्वंगाभिवादनैः मुमुचुः प्रेम बाष्पौघं विरहौत्कण्ठ्यकातराः राजा तमहरयाञ्चक्रे कृतासन परिग्रहं तं भुक्तवन्तं विश्रान्त मासीनं सुखमासने प्रस्रयावनतो राजा प्राहत्येषां च शृण्वतां युधिष्ठिर उवाच अपि स्मरत नो युष्मत् पक्षच्छाया समेधितान् विपद्गणादुषाग्न्यादिर्मोचिता यत्समात्रिकः कया वृत्त्या वर्तितं वः शरद्भीक्षितिमण्डनम् तीर्थानि क्षेत्रमुख्यानि सेवितानीह भूतले भवद्विधा भागवतास्तीर्थभूता स्वयं विभो तीर्थीकुर्वन्ति तीर्थानि स्वान्तस्थेन गदाभृता अपि नः सुहृदस्तात् बान्धवः कृष्णदेवताः दृष्टः श्रुता वा यदवः स्वपुर्यां सुखमासते इत्युक्तो धर्मराजेन सर्वं तत्समवर्णयत् यथानुभूतं क्रमशो विना यदुकुलक्षयं ननवप्रियं दुर्विषहं दृढां स्वयमुपस्थितं नावेदयत्स करुणो दुःखितां द्रष्टुमक्षमः कञ्चित्कालमथावात्सीत् सत्कृतो देववत्सुखम् भ्रातुर्ज्येष्ठस्य श्रेयस्कृत् सर्वेषां प्रीतिमावहन् अभिवृद्धर्मादण्डं यथावदगकारिषु यावद्दधारशूद्रत्वं शापाद्वर्षशतं यमः युधिष्ठिरो लब्धराज्यो दृष्ट्वा पौत्रं कुलन्धरं भ्रातृभिर्लोकपालाभैर्मुमुदे परया श्रिया एवं गृहेषु सक्तानां प्रमत्तानां तदीहया अत्यक्रामदविज्ञातः कालः परमदुस्तरः विदुरस्तदभिप्रीत्य धृतराष्ट्रमभाषत राजन् निर्गम्यतां शीघ्रं पश्येदं भयमागतं प्रतिक्रिया न यस्येह कुतश्चित् कर्हिचित् प्रभु स एव भगवान् कालः सर्वेषां न समागतः येन चैवाभिपन्दोऽयं प्राणैः प्रियतमैरपि जनः सद्यो वियुज्येत किमुता निर्धनादिभिः पितृभ्रातृसुहृत्पुत्रा हतास्ते विगतं वयः आत्मा च जरया ग्रस्तः परगेहमुपाससे अहो महीयसी जन्तुर्जीविताशायया भवान् भीमापवर्जितं पिण्ड मा दत्ते गृहपालवत् अग्निर्निसृष्टो दत्तश्च गरोदाराश्च दूषितः हृतं क्षेत्रं धनं येषां तद्दत्तैरसुभिः कियत् तस्यापि तव देहोऽयं कृपणस्य जिजीविषुः परैत्य निच्छतो जीर्णो जरया वाससि इव गतस्वार्थमिमं देहं विरक्तो मुक्तबन्धनः अविज्ञातगतिर्जह्यात् स वै धीर उदाहृतः ह्यस्वकात् परतो वेह जातनिर्वेद आत्मवान् हृदि कृत्वा हरिं गेहात् प्रव्रजेत् स नरोत्तमः अथो दीचीं दिशं यातु स्वैरज्ञातगतिर्भवान् यतोर्वाक्प्रायशः कालः पुंसां गुणविकर्षणः एवं राजा विदुरेणानुजेन प्रज्ञाचक्षुर्बोधित आजमीढः छित्त्वा स्वेषु स्नेहपाशान् दृढिन्दो निश्चक्राम भ्रातृसन्दर्शिताध्वा पतिं प्रयान्तं सुबलस्य पुत्री
पतिव्रता चानुजगाम साध्वी हिमालयं न्यस्तदंड प्रहर्षं मनस्विनामिव सत्संप्रहारः अजात शत्रु कृत मैत्रो हुताग्निर् विप्रान्नत्वातिल गोभूमिरुक्मैः ग्रहं प्रविष्टो गुरुवंदनाय न चापश्यत् पितरौ सौ वलिं च तत्र संजयमासीनं पप्रच्छोद्विग्नमानसः गावलगणैकनस्तातो वृद्धो हीनश्च नेत्रयोः अम्बा च हतपुत्रार्ता पितृभ्यः क्व गतः सुहृत् अपि मय्यकृतप्रज्ञे हतबन्धुसभार्यया आशंसमानः शमलं गङ्गायां दुःखितोपतत् पितर्युपरते पाण्डौ सर्वान्नः सुहृदश्यसून् अरक्षतां व्यसनतः पितृभ्यौ क्व गतावितः सूत उवाच कृपया स्नेहवैक्लव्यात् सूतो विरहकर्षितः आत्मेश्वरमचक्षाणो न प्रत्याहाति पीडितः विमृज्याश्रूणिपाणेभ्यां विष्टभ्यात्मानुमात्मना अजातशत्रुं प्रत्यूचे प्रभुः पादावनुस्मरन् संजय उवाच नाहं वेद व्यवसितं पृत्रोर्वह कुलनन्दनः गांधार्या वा महाबाहो मिषितोऽस्मि महात्मभिः अथ जगाम भगवान् नारदः सह तुम्बुरुः प्रत्युत्थाया विवाद्याः सानुजोभ्यर्चयन्दिव युधिष्ठिर उवाच नाहं वेदगतिं पित्रोर्भगवन् क्व गतावितः अम्बावाहृतपुत्रार्ता क्व गता च तपस्विनी कर्णधार इवापारे भगवान् पारदर्शकः अथावभाषे भगवान् नारदो मुनिसत्तमः मा कञ्चन शुचो राजन् यदि सर्वशं जगत् लोकः सपाला यस्येमे वहन्ति वलमीषितुः स संयुनक्ति भूतानि स एव वियुनक्ति च यथा गावो नसि प्रोतास्तन्त्यां बद्धा स्वदामभिः वाक्तन्त्यां नामभिर्बद्धा वहन्ति वलमीषितुः यथा क्रीडोपस्कराणां संयोग विगमाविह इच्छया क्रीडितुः स्यातां तथैवेषेच्छया नृणां यन्मन्यसे ध्रुवं लोक मध्रुवं वा न चोभयं सर्वथा न हि शोच्यास्ते स्नेहादन्यत्र मोहजात् तस्माज्जैहङ्गवैक्लव्य मज्ञानकृतमात्मनः कथं त्वनाथा कृपणा वर्तेरंस्ते च मां विना कालकर्मगुणाधीनो देहोऽयं पाञ्चभौतिकः कथमन्यांस्तु गोपायेत् सर्पग्रस्तो यथा परम् अहस्तानि सहस्तानां मम पदानि चतुष्पदां फल्गुनि तत्र महतां जीवो जीवस्य जीवनं तदिदं भगवान् राजन् नेक आत्मात्मनां सदृक् अन्तरोऽनन्तरो भाति पश्यतं माययोरुधा सोऽयमद्य महाराज भगवान् भूतभावनः कालरूपोऽवतीर्णोऽस्य मम भवाय सुरद्विषां निष्पादितं देवकृत्य मवशे सम्प्रतीक्षते तावद् यूयमवेक्षध्वं भवेद् यावदिहेश्वरः धृतराष्ट्रः सहभ्रात्रा गान्धार्या च स्वभार्यया दक्षिणेन हिमवत ऋषीणामाश्रमं गतः श्रोतोभिः सप्तभिर्या वै स्वर्धुनी सप्तधाव्यधात् सप्तानां प्रीतये नाना सप्तस्रोतः प्रचक्षते स्नात्वानुसवनं तस्मिन् हुत्वा चाग्निन्यथा विधि
अभक्ष उपशांतात्मा स आस्ते विगतैषणः जितासनो जितस्वासः प्रत्याहृतषडिन्द्रियः हरिभावनया ध्वस्त रजः सत्त्वतमोमलः विज्ञानात्मनि संयोज्य क्षेत्रज्ञे प्रविलाप्यतम् ब्रह्मण्यात्मानमाधारे घटाम्बरमिवाम्बरे ध्वस्तमायागुणोदरको निरुद्ध करणाशयः निवर्तिताखिलाहार आस्ते स्थाणुरिवाचलः तस्यान्तरायो मैवाभुः सन्न्यस्ताखिलकर्मणः स वा अद्यतनाद्राजन् परतः पञ्चमे हनि कलेवरं हास्यति स्वं तच्च भस्मी भविष्यति दह्यमाग्नेर्निभिर्देहे पत्युः पत्नी सहोटजे वहिस्थिता पतिं साध्वी तमग्निमनुवेक्षति विदुरस्तु तदाश्चर्यं निशाम्य कुरु नन्दन हर्षशोकयुतस्तस्माद् गन्ता तीर्थनिषेवकः इत्युक्त्वाथारोहत्स्वर्गं नारदः सह तुम्बुरुः युधिष्ठिरोवचस्तस्य हृदि कृत्वा जहाच्छुचः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने त्रयोदशोऽध्यायः। अथ चतुर्दशोऽध्यायः। सूत उवाच सम्प्रस्थिते द्वारकायां धिष्णौ बन्धुदृक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विशेषितम् व्यतीताः कतिचिन्मासास्तदा नायात्ततोऽर्जुनः ददर्शघोररूपाणि निमित्तानि कुरुद्वः कालस्य च गतिं रौद्रां विपर्यस्ततुर्धर्मिणः पापीयसीं नृणां वार्तां क्रोधलोभानृतात्मनां जिह्मप्रायं व्यवहृतं साठ्यमिश्रं च सौहृदं पितृमातृसुहृद्भ्रातृ दंपतीनां च कल्कनं निमित्तान्यत्यरिष्टानि काले त्वनुगते नृणां लोभाद्यधर्मप्रकृतिं दृष्टो वाचानुजं नृपः युधिष्ठिरो वाच सम्प्रेषितो द्वारकायां जिष्णुर्बन्धुदृक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विचेषितम् गताः सप्ताधुना मासा भीमसेन तवानुजः नायाति कस्य वा हेतुर्नाहं वेदेधमञ्जसा अपि देवर्षिणादिष्टः सकालोऽयमुपस्थितः यदात्मनोऽङ्गमाक्रीडं भगवानुसृक्षति यस्मान्नः सम्पदो राज्यं दारः प्राणः कुलं प्रजाः आसन् सपत्न विजयो लोकाश्यो यदनुग्रहात् पश्योत्पातान्नरव्याघ्र दिव्यान् भौमान् सदैहिकान् दारुणान् संसतो दूराद् भयं नो बुद्धिमोहनम् उर्वक्षिबाहवो मह्यं स्फुरत्यङ्गपुनः पुनः बेपथोश्चापि हृदये आराद्धास्यन्ति विप्रियम् शवैशोध्यन्तमादित्योमभिरोत्य नलानना मामङ्गसारमेयोयमभिरेभत्यभीरुवत् सस्ताः कुर्वन्ति मां सव्यं दक्षिणं पशवोपरे वाहांश्यपुरुषव्याघ्रो लक्षये रुदतो मम मृत्युदूतः कपोतोय मुलूकः कम्पयन्मनः प्रत्युलोकस्य कोहानैरनिद्रौ शून्यमिच्छतः धूम्रादिशपरिधयः कम्पते भूसहाद्रिभिः निर्घातस्य महांस्तातौ साकं च स्तनयत्नुभिः वायुर्वातीखरस्पर्शो रजसा विसृजंस्तमः असृग्वर्षन्ति जलदा भीमः सौमिव सर्वतः सूर्यं हतप्रभं पश्यो
ग्रहमर्दम मिथो दिवी संसत्कुकुलैर्भूतगणैर्ज्वलिते इव रोदसी नदो नद्याश्च छविताः सरांसि च मनांसि च न ज्वलत्यग्निराज्येन कालोऽयं किं विधास्यति न पिबन्ति स्तनं वस्सा न दुह्यन्ति च मातरः रुदन्त्यश्रुमुखा गावो न हृष्यत्यंसृवार्वृजे दैवतानि रुदन्तीव स्वेध्यन्ति ह्युच्चलन्ति च इमे जनपदा ग्रामाः पुरो ध्यानाकराश्रमाः भ्रष्टश्रियो निरानन्दाः किमघं दर्शयन्ति नः मन्य एतैर्महोत्पातैर्नूनं भगवतः पदैः अनन्यपुरुषश्रीभिर्हीना भूर्हत सौभगा इति चिन्तयतस्तस्य दृष्टारिष्टेन चेतसा राज्ञप्रत्यागमद्ब्रह्मन् यदपुर्यः कपिध्वजः तं पादयोर्निपतितौ मयथा पूर्वमातुरम् अधोवदन्मविन्दून् सृजन्तं नयनाब्जयोः विलोक्योद्विग्नहृदयो भिक्षायो मनुजं नृपः पृच्छति स्म सृहिन्मध्ये संस्मरन्नारिदीरितं युधिष्ठिरोवाच कच्चिदानतपुर्यान्नः स्वजना सुखमासते मदभोजितसार्हार्हौ सात्वतान्धकवृष्णयः शूरो मातामहः कच्चिद् स्वस्त्यास्ते वाथमारिषः मातुलः सानुजः कश्चित् कुसल्या नकदुन्धुवी सत्तस्वसारस्तत्पत्न्यो मातुलान्यः सहात्मजाः आसते शश्नुषः क्षेमं देवकी प्रमुखः स्वयं कश्चिद् राजा हुको जीवत्यसत्पुत्रोऽस्य जानुजः हृदीकससुतो क्रूरो जयन्तौ गदसारणाः आसते कुशलं कच्चिद् ये च शत्रुजिदादयः कच्चिदास्ते सुखं रामो भगवान् सात्वतां प्रभुः प्रद्युम्न सर्ववृष्णीनां सुखमास्ते महारथः गम्भीररयो निरुद्धो वर्धते भगवानुतौ सुसेणश्चारुदेष्णश्च शाम्बो जाम्बुवती सुतः अन्ये च कार्ष्णिप्रवराः सपुत्रा ऋषभादयः तथैवानुचरः सौरैः श्रुतदेवोद्धवादयः सुनन्दनन्दशीष्णन्या ये चान्येषा त्वतर्षभाः अपि स्वस्ते आसते सर्वे रामकृष्णभुजाश्रयाः अपि स्मरन्ति कुशलो मश्माकं बद्धसौहृदाः भगवानपि गोविन्दो ब्रह्मण्यो भक्तवत्सलः कच्चित्पुरेषु धर्मायां सुखमास्ते सुहृद्व्रतः मङ्गलाय च लोकानां क्षेमाय च भवाय च आस्ते यदकुलाम्बोधा वाद्योऽनन्तसख पुमान् यदबाहुदण्डगुप्तायां स्वपुर्यां यदवोर्चिताः क्रीडन्ति परमानन्दं महापौरुषिका इव यत्पादशुश्रूषणमुख्यकर्मणा सत्यादयोऽध्यष्टसहस्रयोषितः निर्जित्य सङ्ख्ये तिरसांस्तथा शिशो हरन्ति वज्रायुधवल्लभोचिताः यद्बाहुदण्डाभ्युदयानुजीविनो यदोऽप्रवीराह्य कुतो भयामुहुः अधिक्रमत्यङ्घ्रिभिराहृतां बलात् सभां सुधर्मं सुरसत्तमोचिताम् कच्चित्ते नामयं तातो भ्रष्टतेजाभिभासि मे अलब्धमानोऽवज्ञातः किं वा तात चिरोषितः कच्चिन्नाभिहतो भावैः सद्दादिभिर्मङ्गलैः न दत्तमुक्तमर्थेभ्य आशया यत्प्रतिश्रुतं कच्चित्त्वं ब्राह्मणं बालं गाम्बृद्धं रोगिणं श्रियं शरणोपसृतं सत्त्वं नात्याख्यैः शरणप्रदः कच्चित्त्वं नागमो गम्यां गम्यां वा सत्कृतां स्त्रियं वराजितो बाथ भवान्
नोत्तमैर्ना समैपथि अपेश्वेत् पर्यभङ्क्थास्त्वं सम्भोज्यान् वृद्धबालकान् जुगोप्सितं कर्म किञ्चित् कृतवान् यदक्षमं कश्चित् प्रेष्टतमेनाथो हृदयेनात्मबन्धुना शून्योऽस्मि रहितो नित्यं मन्यसे तेऽन्यथा नरो इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे युधिष्ठिरवितर्को नाम चतुर्दशोऽध्यायः। अथ पञ्चदशोऽध्यायः। सूत उवाच एवं कृष्णसखः कृष्णो भ्रात्रा राज्ञा विकल्पितः नानाशङ्कास्पदं रूपं कृष्णविश्लेषकर्षितः शोकेन शुष्यद्वदन हृत्सरोजो हतप्रभः विभुं तमेवानुध्यायन्नाशक्नोत्प्रतिभाषितुं कृच्छ्रेण संस्तभ्य शुचः पाणिनामृज्यनेत्रयोः परोक्षेण समुन्नद्ध प्रणयौत्कण्ठ्यकातरः सख्यं मैत्रीं सौहृदं च सारथ्यादिषु संस्मरन् नृपमग्रजमित्याह वाष्पगद्गदया गिरा। अर्जुन उवाच वञ्चितोऽहं महाराज हरिणा बन्धुरूपिणा येन मेऽपहृतं तेजो देवविस्मापनं महत् यस्य क्षणवियोगेन लोको ह्यप्रियदर्शनः उक्थेन रहितो हि एष मृतकः प्रोच्यते यथा यत्संश्रयाद्रुपदगेहमुपागतानां राज्ञां स्वयं वरमुखे स्मर दुर्मदानां तेजो हृतं खलु मयाभिहतश्च मत्स्यः सज्जीकृतेन धनुषाधिगता च कृष्णा यत्सन्निधावहमुखाण्डवमग्नयेदा मिन्द्रं च सामर्गणं तरसा विजित्य लब्धा सभामयकृताद्भुतशिल्पमाया दिग्भ्यो हरण्रिपतयो बलिमध्वरेते यत्तेजसा नृपशिरोङ्घ्रिमहन्मखार्थे आर्योऽनुजस्तव गजायुतसत्त्ववीर्यः तेनाहृताः प्रमथनाथमखाय भूपा यन्मोचितास्तदनयन् बलिमध्वरेते पत्न्यास्तवाधिमखक्लृप्तमहाभिषेक श्लाघिष्ठचारुकबरं कितवैः सभायां स्पृष्टं विकीर्य पदयोः पतिताश्रुमुख्या यस्तत्स्त्रियो क्रतहतेश विमुक्तकेशाः यो नो जुगोपवनमेत्यदुरन्तकृच्छ्राद् दुर्वाससो रिरचितादयुताग्रभुग्यः शाकान्न शिष्टमुपयोज्ययतस्त्रिलोकीं तृप्ता ममंस्तसलिले विनिमग्नसङ्घः यत्तेजसाथ भगवान् युधिशूलपाणिर् विस्मापितः स गिरिजोऽस्त्रमदान्निजं मे अन्येऽपि चाह ममुनैव कलेवरेण प्राप्तो महेन्द्रभवने महदासनार्धं तत्रैव मे विहरतो भुजदण्डयुग्मं गाण्डीवलक्षणमरातिवधाय देवाः सेन्द्राश्रिता यदनुभावितुमाजमीढ तेनाहमद्यमुषितः पुरुषेण भूम्ना यद्बान्धवः कुरु बलाब्धिमनन्तपार मेको रथेन ततरेहमतार्यसत्त्वं प्रत्याहृतं बहुधनं च मया परेषां तेजास्पदं मणिमयं च हृतं शिरोभ्यः यो भीष्मकर्णगुरुशल्य च मूष्वदभ्र राजन्यवर्यरथमण्डलमण्डितासु
अग्रेचरो मम विभो रथयूथपाना मायुर्मनांसि च दृशा सह ओज आर्चत यद्दोष्यु मा प्रणिहितं गुरुभीष्मकर्ण नप्त्रित्रिगर्तशलसैन्धव बाल्लिकाद्यैः अस्त्राण्यमोघमहिमानि निरूपितानि नोपस्पृशुर्नृहरिदासमिवासुराणि सौत्येवृतः कुमतिनात्मद ईश्वरो मे यत्पादपद्ममभवाय भयन्ति भव्याः मां श्रान्तवाहमरयो रथिनो भुविष्ठं न प्राहरन् यदनुभावनिरस्तचित् नर्माण्युदाररुचिरस्मितशोभितानि हे पार्थ हेऽर्जुन सखे कुरु नन्दनेति सञ्जल्पितानि नरदेव हृदि स्पृशानि स्मर्तुर्लुठन्ति हृदयं मम माधवस्य शय्यासनाटन विकत् थन भोजनादि श्वैक्याद्वयस्य ऋतवानिति विप्रलब्धः सख्युः सखेव पितृवत्तनयस्य सर्वं सेहे महान् महितया कुमते रघं मे सोऽहं नृपेन्द्ररहितः पुरुषोत्तमेन सख्या प्रियेण सुहृदा हृदयेन शून्यः अध्वन्युरुक्रमपरिग्रहमङ्गरक्षन् गोपैरसद्भिरबलेव विनिर्जितोऽस्मि तद्वै धनुस्त इषवः सरथो हयास्ते सोऽहं रथी नृपतयो यत आनमन्ति सर्वं क्षणेन तदभूदसदीशरिक्तं भस्मन्हुतं कुहकराद्धमिवोप् तमुष्याम् राजंस्त्वयाभिपृष्टानां सुहृदां नः सुहृत्पुरे विप्रशापविमूढानां निघ्नतां मुष्टिभिर्मिथः वारुणीं मदिरां पीत्वा मदोन्मथितचेतसाम् अजानतामिवान्योन्यं चतुःपञ्चावशेषिताः प्रायेणैतद्भगवत ईश्वरस्य विचेष्टितं मिथो निघ्नन्ति भूतानि भावयन्ति च यन्मिथः जलौकसां जले यदवन्महान्तो दन्त्यणीयसः दुर्बलान् बलिनो राजन् महान्तो बलिनो मिथः एवं बलिष्ठैर्यदुभिर्महद्भिरितरान् विभुः यदून् यदुभिरन्योन्यं भूभारान् सञ्जहारः देशकालार्थयुक्तानि हृत्तापोपशमानि च हरन्ति स्मरतश्चित्तं गोविन्दाभिहितानि मे सूत उवाच एवं चिन्तयतो जिष्णोः कृष्णपादसरोरुहं सौहार्देनातिगाढेन शान्तासीद् विमलामतिः वासुदेवाङ्घ्रियनुध्यान परिब्रंहितरङ्घसा भक्त्या निर्मथिता शेष कषायधिषणोऽर्जुनः गीतं भगवता ज्ञानं यत्तत्सङ्ग्राममूर्धनि कालकर्मतमोरुद्धं पुनरध्यगमद्विभुः विशोको ब्रह्म सम्पत्त्या सञ्छिन्नद्वैतसंशयः लीनप्रकृतिनैर्गुण्यादलिङ्गत्वादसम्भवः निशम्य भगवन्मार्गं संस्थां यदुकुलस्य च स्वपथाय मतिं चक्रे निभृतात्मा युधिष्ठिरः प्रथाप्यनुश्रुत्य धनञ्जयोदितं नाशं यदूनां भगवद्गतिं च ताम् एकान्तभक्त्या भगवत्यधोक्षजे निवेशितात्मोपररामसंसृतेः यया हरद्भुवो भारं तां तनुं विजहावजः कण्टकं कण्टकेनेव द्वयं चापीषितुः समं
यथा मत्स्यादि रूपाणि धत्ते जहियादि यथा नटः भूभारः क्षपितो येन जहौ तच्च कलेवरम्। यदा मुकुन्दो भगवानिमां महीं जहौ स्वतन्वा श्रवणीय सत्कथः तदा हरेवा प्रतिबुद्धचेतसा मधर्महेतुः कलिरन्ववर्तत। युधिष्ठिरस्तत्परिसर्पणं बुधः पुरे च राष्ट्रे च गृहे तथात्मनि विभाव्य लोभान्नृतजिंहहिंसनाद्यधर्मचक्रं गमनाय पर्यधात्। स्वराट्पौत्रं विनयिनो मात्मनः सुसमं गुणैः तोयनीव्याः पतिं भूमेरभ्यषिञ्चद्गजाह्वये मथुरायां तथा वज्रं शूरसेनपतिं ततः प्राजापत्यां निरूप्येष्टिमग्नीनपि वदीश्वरः विसृज्य तत्र तत्सर्वं दुकूलवलयादिकम् निर्ममो निरहंकारः सञ्छिन्नाशेषबन्धनः वाचं जुहाव मनसि तत्प्राण इतरे च तं मृत्यावपानं सोत्सर्गं तं पञ्चत्वे ह्यजोहवीत् त्रित्वे हुत्वाथ पञ्चत्वं तच्चैकत्वे जुहोन्मुनिः सर्वमात्मन्यजुहवीद् ब्रह्मण्यात्मानमव्यये। चीरवासा निराहारो बद्धवां मुक्तमूर्धजः दर्शयन्नात्मनोरूपं जडोन्मत्तपिशाचवत् अनपेक्षमाणो निरगादश्रणवन् बधिरो यथा उदीचीं प्रविवेशाशां गतपूर्वां महात्मभिः हृदि ब्रह्म परं ध्यायन्नावर्तेत यतो गतः। सर्वे तमनु निर्जग्मुर्भ्रातरः कृतनिश्चयाः कलिना धर्ममित्रेण दृष्ट्वा स्पृष्टाः प्रजा भुवि ते साधुकृत सर्वार्था ज्ञात्वात्यन्तिकमात्मनः मनसा धारयामासुर्वैकुण्ठचरणाम्बुजम्। तद्ध्यानोद्रिक्तया भक्त्या विशुद्धधिषणाः परे तस्मिन्नारायणपदे एकान्तमतयो गतिम् अवापुर्दुरवापां ते असद्भिर्विषयात्मभिः विधूतकल्मषास्थाने विरजेनात्मनैव हि। विदुरोऽपि परित्यज्य प्रभासे देहमात्मवान् कृष्णावेशेन तच्चित्तः पितृभिः स्वक्षयं ययौ द्रौपदी च तदाज्ञाय पतीनामनपेक्षतां वासुदेवे भगवती ह्येकान्तमतिरापतम्। यश्रद्धयैतद् भगवत्प्रियाणां पाण्डोः सुतानामिति सम्प्रयाणम् शृणोत्यलं स्वस्त्ययनं पवित्रं लब्ध्वा हरौ भक्तिमुपैति सिद्धिम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे पाण्डवस्वर्गारोहणं नाम पञ्चदशोऽध्यायः। अथ षोडशोऽध्यायः। सूत उवाच ततः परीक्षे द्विजवर्यशिक्षया महीं महाभागवतः ससासुः यथा हि सूत्यामभिजातको विदाः समाधिसन्विप्रमहद्गुणस्तथा स उत्तरस्य तनया मुपयेमो इरावतीं जनमेजयाधीशतुरा तस्यामुत्पादयस्सुतान् आजहाराश्वमेधां स्त्रीन् गङ्गायां भूरिदक्षिणान् शारद्वतं गुरुं कृत्वा देवा यत्राक्षिगोचराः निजग्राहौ जशावीरः कलिं दिग्विजये क्वचित्।
नृपलिंगधरम शूद्रम घ्नन्तं गोमिथुनम पदा। शौनक उवाच कस्य हेतुर्निजग्राहो कलिम दिग्विजये नृपः नृदेव चिन्नधृक् शूद्रौ कोशौ गां यः पदाहनत् तत्कथ्यतां महाभागो यदि कृष्णकथाश्रयम् अथवाश्य पदां भोजो मकरन्दलिहांसताम् किमन्यैरसदालापै रायुषो यदसदव्ययः क्षुद्रायुषां नृणामङ्गो मर्त्यानामृतमिच्छताम् इहोपहूतो भगवान् मृत्युः सामित्रकर्मणि न कश्चिन्म्रियते तावद् यावदास्त इहन्तकः। एतदर्थं हि भगवान् नाहूत परमर्षिभिः अहो नरलोके पीयेतो हरिलीलामृतं वचः। मन्दस्य मन्दप्रज्ञस्य वयो मन्दायुषस्य वै निद्रया ह्रियते नक्तं देवाचो व्यर्थकर्मभिः। सूत उवाच यदा परीक्षेत् कुरुजाङ्गले शृणोत् कलिं प्रविष्टं निजचक्रवर्तिते निशम्य वार्ता मनति प्रियं ततः सरासनं संयुगशोण्डिरा ददे स्वलङ्कृतं श्याम तुरङ्गयोजितं रथं मृगेन्द्रध्वजमाश्रितः पुरात् वृतो रथास्वद्विपत्तियुक्तया स्वसेनया दिग्विजयाय निर्गतः। भद्राश्वं केतुमालञ्च भारतं चोत्तरान् कुरून् किं पुरुषादीनि वर्षाणि विजेत्यौ जगृहे बलिं तत्र तत्रोपसृणवानः स्वपूर्वेषां महात्मनां प्रगीयमाणञ्च यशः कृष्णमाहात्म्यसूचकम्। आत्मानञ्च परित्रातो मस्वत्थाम्नो स्रतेजसः स्नेहञ्च वृष्णिपार्थानां तेषां भक्तिं च केशवे तेभ्यः परमसन्तुष्टः प्रीत्योज्जृम्भितलोचनः। महाधनानिवासांसि ददौ हारान्महामनाः सारथ्यपार्षदसेवनसख्यदौत्य वीरासनानुगमनस्तवनप्रणामान् स्निग्धेषु पाण्डुषु जगत्प्रणतिं च विष्णोर्भक्तिं करोत् नृपतिश्चरणारविन्दे। तस्यैवं वर्तमानस्य पूर्वेषां वृत्तिमन्वहं नातिदूरे किलाश्चर्यं यदासीत्तन्निबोधमे। धर्मः पदैकेन चरन् भिक्षायामुपलभ्यगां प्रच्छते स्माश्रुवदनां विवस्सामिव मातरम्। धर्म उवाच कच्चिद्भद्रे नामयमात्मनस्ते वेच्छायासिं मिलायते सन्मुखेन आलक्षये भवती मन्तराधिं दूरे बन्धुं शोचसि कच्चनाम्भौ पादैर्नूनं शोचसि मैकपादौ। मात्मानं वा वृषलैर्भोक्ष्यमाणम् आहो सुरादीन् हृतयज्ञभागान् प्रजा उतस्विन्भगवत्य वर्षति। अरक्ष्यमाणः स्त्रिय ऊर्विवालान् शोचस्यतो पुरुषादैरिवार्तान् वाचं देवीं ब्रह्मकुले कुकर्म ब्रह्मणे राजकुले कुलाग्र्यान् किं छत्रबन्धून् कलिनोपसृष्टान् राष्ट्राणि वा तैरवरोपितानि। इतस्ततो वासनपानुवासः स्नानव्यवायोन्मुखजीवलोकं यदवाम्बते भूरिभरावतारौ कृतावतारस्य हरिर्धरित्री। अन्तर्हितस्य स्मरति विसृष्टा कर्माणि निर्वाणविलम्बितानि। इदं ममाचक्ष्वतवाधिमूलं वसुन्धरे येन विकर्षितासि कालेन वाते बलिनां वलीयसा सुरार्चितं किं ह्रतमम्बसौभगम्। धरण्युवाच भवान् हि वेद तत्सर्वं यन्मां धर्मानुपृच्छसि चतुर्भिर्वर्तसे येन वादैलोकसुखावहैः सत्यं शौचं दया शान्ति त्यागः सन्तोष आर्जवं समोदमस्तपः साम्यं
तितिक्षो परति स्मृतम् ज्ञानम विरक्तिरैश्वर्यम् शौर्यम् तेजो बलम् स्मृतिः स्वातन्त्र्यम् कौशलम् कान्तिर् धैर्यम् मार्दवमेव च प्रागल्भ्यम् प्रश्रयशीलम् सह ओजो बलम् भगः गाम्भीर्यम् स्थैर्यमास्तिक्यम् कीर्तिर्मानोऽनहङ्कृतिः एते चान्ये च भगवन् नित्या यत्र महागुणाः प्रार्थ्या महत्त्वमिच्छद्भिर्न वियन्ति स्म कर्हि चेत् तेनाहं गुणपात्रेण श्रीनिवासेन साम्प्रतम् शोचामि रहितं लोकम् आप्नना कलिनीक्षितम् आत्मानं चानुशोचामि भवन्तं चामरोत्तमम् देवान् पैतॄन् नृसीन् साधून् सर्वान् वर्णांस्तथाश्रमान् ब्रह्मादयो बहुतिथं यदपाङ्गमोक्ष कामास्तपःसमुचरन् भगवत्प्रपन्नाः सा श्रीस्ववासमरविन्दवनं विहाय यत्पादशौ भगमलं भजते नुरक्ता तस्याहमब्जकुलशाङ्कुलकेतुकेतैः श्रीमत्पदैर्भगवतः समलङ्कृताङ्घी त्रीनत्यरोच उपलभ्य ततो विभूतिम् लोकान्समां भ्रसजोऽस्म्यतीं तदन्ते यो वै ममातिभरमासुरवंशराज्ञा मक्षौहणी सतमपानुददात्मतन्त्रः त्वां दोस्तमुपमदमात्मनि पौरुषेण सम्पादयन् यदशुरम्य विवदृदङ्गम् का वा सहेतविरहं पुरुषोत्तमस्य प्रेमावलोकरुचिरस्मितवल्गुजल्पै स्थैर्यं समानमहरन्मधुमानिनीनां रोमोत्सवो मम यदङ्घ्रिविटङ्कितायाः तयोरेवं कथयतोः पृथ्वीधर्मयोस्तता परीक्षिन्नाम राजर्षिः प्राप्तप्राचीं सरस्वतीम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्दे पृथ्वीधर्मसंवादो नाम षोडशोऽध्यायः। अथ सप्तदशोऽध्यायः। सूत उवाच तत्र गोमिथुनं राजा हन्यमानमनाथवत् दण्डहस्तं च वृषलं ददृशे नृपलाञ्छनम् वृषं मृडालधवलं मेहन्तमिव बिभ्यतं वेपमानं पदैकेन सीदन्तं शूद्रताडितं गां च धर्मदुघां दीनां भृशं शूद्रपदाहतां विवत्सां साश्रुवदनां क्षामां यवसमिच्छतीं पप्रच्छ रथमारूढः कार्तस्वरपरिच्छदम् मेघगम्भीरया वाचा समारोपितकार्मुकः कस्त्वं मच्छरणे लोके बलाद्धंस्य बलान् बली नरदेवोऽसि वेषेण नटवत्कर्मणाद्विजः यस्त्वं कृष्णे गते दूरं सह गाण्डीवधन्वना शोच्योऽस्य शोच्यान् रहसि प्रहरन् वधमर्हसि त्वं वा मृडालधवलः पादैर्न्यूनः पदाचरन् वृषरूपेण किं कश्चित् देवो नः परिखेदयन् न जातु पौरवेन्द्राणां दोर्दण्डपरिरम्भिते भूतले नुपतन्त्यस्मिन् विना ते प्राणिनां शुचः मा सौरभेयानुशुचो व्येतु ते वृषलाद्भयं मा रोदीरम्बभद्रन्ते खलानां मयिषास्तरी यस्य राष्ट्रे प्रजाः सर्वास्त्रस्यन्ते साध्व्यसाधुभिः तस्य मत्तस्य नश्यन्ति कीर्तिरायुर्भगो गतिः एष राज्ञां परो धर्मो ह्यार्तानामार्तिनिग्रहः अत एनं वधिष्यामि भूतद्रोहमसत्तमं को वृश्चत्तव पादांस्त्रीन् सौरभेय चतुष्पद मा भूवंस्त्वादृशा राष्ट्रे राज्ञां कृष्णानुवर्तिनाम् आख्याहि वृषभद्रं वः साधूनाम कृतागसाम् आत्मवैरूप्यकर्तारं पार्थानां कीर्तिदूषणम्
जनैनाघस्य घं युञ्जन् सर्वतोऽस्य च मद्भयम् साधूनां भद्रमेव स्यादसाधुदमने कृते अनागस्विह भूतेषु य आगस्कृन्निरङ्कुशः आहर्तास्मि भुजं साक्षादमर्त्यस्यापि साङ्गदं राज्ञो हि परमो धर्मः स्वधर्मस्थानुपालनं शासतोऽन्यान्यथा शास्त्रमनापद्युत्पथानिह धर्म उवाच एतद्वः पाण्डवेयानां युक्तमार्ताभयं वचः येषां गुणगणैः कृष्णो दौत्यादौ भगवान् कृतः न वयं क्लेशबीजानि यतः स्युः पुरुषर्षभ पुरुषं तं विजानीमो वाक्यभेदविमोहिताः केचिद्विकल्पवसना आहुरात्मानमात्मनः दैवमन्ये परे कर्म स्वभावमपरे प्रभुम् अप्रतर्क्यादनिर्देश्यादिति केष्वपि निश्चयः अत्रानुरूपं राजर्षे विमृश स्वमनीषया सूत उवाच एवं धर्मे प्रवदति स सम्राड्विजसत्तमो समाहितेन मनसा विखेदः पर्यचष्टतम् राजोवाच धर्मं ब्रवीषि धर्मज्ञ धर्मोऽसि वृषरूपधृक् यदधर्मकृतस्थानं सूचकस्यापि तद्भवेत् अथवा देवमायाया नूनं गतिरगोचरा चेतसो वचसश्चापि भूतानामिति निश्चयः तपःशौचं दया सत्यमिति पादाः कृते कृताः अधर्मांशैस्त्रयो भग्नाः स्मयसङ्गमदैस्तव इदानीं धर्मपादस्ते सत्यं निर्वर्तयेद्यतः तं जिघृक्षत्यधर्मोऽयमनृते नैधितः कलिः इयं च भूर्भगवता न्यासितोरुभरा सती श्रीमद्भिस्तत्पदन्यासैः सर्वतः कृतकौतुका शोचत्यश्रुकला साध्वी दुर्भगे वोज्झिताधुना अब्रह्मण्या नृपव्याजाः शूद्रा भोक्ष्यन्ति मामिति इति धर्मं महीं चैव सान्त्वयित्वा महारथः निशातमाददे खड्गं कलये धर्महेतवे तं जिघांसुमभिप्रेत्य विहाय नृपलाञ्छनं तत्पादमूलं शिरसा समगाद्भयविह्वलः पतितं पादयोर्वीरः कृपया दीनवत्सलः शरण्यो नावधीच्छ्लोक्य आह चेदं हसन्निव राजोवाच नते गुडाकेशयशोधराणां बद्धाञ्जलेर्वै भयमस्ति किञ्चित् न वर्तितव्यं भवता कथञ्चन क्षेत्रे मदीये त्वमधर्मबन्धुः त्वां वर्तमानं नरदेवदेहेष्वनुप्रवृत्तोऽयमधर्मपूगः लोभो नृतं चौर्यमनार्यमङ्घो ज्येष्ठा च माया कलहश्च दम्भः न वर्तितव्यं तदधर्मबन्धो धर्मेण सत्येन च वर्तितव्ये ब्रह्मा वर्ते यत्र यजन्ति यज्ञैर्यज्ञेश्वरं यज्ञवितान् विज्ञाः यस्मिन् हरिर्भगवानिज्यमान इज्या मूर्तिर्यजतां शं तनोति कामानमोघान् स्थिरजङ्गमानामन्तर्बहिर्वायुरिवैष आत्मा सूत उवाच परीक्षितैव मादिष्टः सकलिर्जातवेपथुः तमुद्यतासि माहेदं दण्डपाणिमिवोद्यतं कलिरुवाच यत्र क्वचन वत्स्यामि सार्वभौम तवाज्ञया लक्षये तत्र तत्रापि त्वामात्तेषु शरासनं तन्मे धर्मभृतां श्रेष्ठ स्थानं निर्देष्टुमर्हसि यत्रैव नियतो वत्स्य आतिष्ठंस्तेऽनुशासनं सूत उवाच
अभ्यर्थितस्तदा तस्मै स्थानानि कलये ददौ द्यूतं पानं स्त्रियस्सूना यत्रा धर्मश्चतुर्विधः पुनश्च याचमानाय जातरूपमदात् प्रभुः ततो नृतं मदं कामं रजो वैरं च पञ्चमम् अमूनि पञ्चस्थानानि ह्यधर्मप्रभवः कलिः औत्तरेयेण दत्तानि न्यवसत्तन्निदेशकृत् अथैतानि न सेवेत बुभूषुः पुरुषः क्वचित् विशेषतो धर्मशीलो राजा लोकपतिर्गुरुः वृषस्य नष्टां स्त्रीन् पादान् तपःशौचं दयामिति प्रतिसन्दध आश्वास्य महीं च समवर्धयत् स एष एतर्हि अध्यास्त आसनं पार्थिवोचितं पितामहेनोपन्यस्तं राज्ञारण्यं विविक्षता आस्ते धुना स राजर्षिः कौरवेन्द्रश्रियोल्लसन् गजाभये महाभागश्चक्रवर्ती बृहच्छ्रवाः इत्थं भूतानुभावोय मभिमन्युसुतो नृपः यस्य पालयतः क्षोणीं यूयं सत्राय दीक्षिताः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे कलिनिग्रहो नाम सप्तदशोऽध्यायः। अथाष्टादशोऽध्यायः। सूत उवाच यो वै द्रोणस्त विप्लुष्टो न मातु रुदरे मृतः अनुग्रहाद् भगवतः कृष्णस्याद्भुतकर्मणः ब्रह्मकोपोत्थितादियस्तु तक्षकात् प्राणविप्लवात् न सम्मुमोहोरुभयाद् भगवत्यर्पिताशयः उत्सृज्य सर्वतः सङ्गं विज्ञाता जितसंस्थितिः वैयासकीर्जहौ शिष्यो गङ्गायां स्वं कलेवरम् नोत्तमश्लोकवार्तानां जुषतां तत्कथामृतं स्यासम्भ्रमोऽन्तकालेऽपि स्मरतां तत्पदाम्बुजम् तावत्कलिर्न प्रभवेत् प्रविष्टोऽपीह सर्वतः यावदीशो महानुर्व्यामाभिमन्यव एकराट् यस्मिन्हनियर्येव भगवानुससर्जगां तदैवेह्यानुवृत्तो शावधर्मप्रभवकलिः नानुद्वेष्टिकलिं सम्राट् सारङ्गो इव सारभोग् कुशलान्यासु सिध्यन्ति नेतराणि कृतानि यत् किं न बालेषु शूरेणो कलिनाधीरभीरुणा अप्रमत्ता प्रमत्तेषु यो व्रको नृषु वर्तते उपवर्णितमेतद्वः पुण्यं पारीक्षितं मया वासुदेव कथोपेतो माख्यानं यद् पृच्छत याः कथा भगवत कथनीयोरुकर्मणः गुणकर्माश्रया पुंभि संसेव्यास्ता बभूषुभि ऋषय ऊचुः सूतजीव समः सौम्यौ शाश्वतीर्विशदं यशः यस्त्वं संससि कृष्णस्य मर्त्या नाममृतं हिनः कर्मण्यस्मिन्ननाश्वासे धूमधूम्रात्मनां भवान् आपाययत् गोविन्दो पादपद्माशवं मधु तुलयामोल्लवेनापि न स्वर्गं न पुनर्भवम् भगवत्सङ्गसङ्गस्य मर्त्यानां किमुताशिषः को नाम तृप्येत् रसवेत्कथायां महत्तमैकान्तपरायणस्य नान्तं गुणानां गुणस्य जग्मुर्योगेश्वराये भवपाद्ममुख्या तन्नो भवान् वै भगवत्प्रधानो महत्तमैकान्तपरायणस्य हरेरुदारं चरितं विशुद्धं शुश्रूषतां नो वितनोतु विद्वन् स वै महाभागवतः परीक्षेत् येनापवर्गाख्यमदब्रबुद्धिः ज्ञानेन वैयासिकशब्देनो भेजे खगेन्द्रध्वजपादमूलं तन्नः परं पुण्यसमृतार्थो माख्यानमत्यद्भुतयोगनिष्ठम् आख्यायनन्ताचरितोपपन्नम् पारीक्षितं भागवताभिरामं सूत उवाच अहो वयं जन्मभृतोद्यहास्म वृद्धानुवृत्त्यापि विलोम जाताः दौष्कुल्यमाधिं विदुनोति शीघ्रं
महत्तमानाम विधान योगः कुतः पुनर्गृणतो नाम तस्य महत्तमैकान्तपरायणस्य योऽनन्तशक्तिर्भगवानन्तो महद्गुणत्वादियमनन्तमाहुः एतावतालं ननु सूचितेन गुणैरसाम्यानतिशायनस्य हेत्वेतरान् प्रार्थयतो विभूतिर् यस्याङ्घ्ररेणुं जुषते न भीप्षोः अथापि यत्पादनखावसृष्टं जगद्विरिञ्चोपहृतार्हलाम्भः शेषं पुनात्यन्यतमो मुकुन्दात् को नाम लोके भगवत्पदार्थः यत्रानुरक्ताः सहसैव धीरा व्यपोह्य देहादिसुसङ्गमूढं व्रजन्ति तत्पारमहंसमन्त्यम् यस्मिन्नहिंसोपशमस्वधर्म अयं हि पृष्टोर्यमणो भवद्भिः राचक्ष आत्मा भगमूत्र यावान् नभ पतत्यात्मसमं पतत्रिण तथा समं विष्णुगतिं विपश्यतः एकदा धनुरुद्यम्य विचरन् मृगयाम्बने मृगाननुगतः श्रान्तः क्षुदितस्त्रिशतो भृशं जलाशयमचक्षाणः प्रववेश तमाश्रमं ददर्श मुनिमासीनं शान्तं वीलितलोचनं प्रतिरुद्धेन्द्रियप्राणो मनोबुद्धिमुपारतं स्थानत्रयात्परं प्राप्तं ब्रह्मभूतमविक्रियं विप्रकीर्णजटाच्छन्नं रौरवीणाजिनेन च विप्रकीर्णजटाच्छन्नं रौरवीणाजिनेन च विशुष्यत्तालुरूदकं तथा भूतमयाचत अलब्धो तृणभूम्यादि रसं प्राप्ताढ्यसूनृतः अवज्ञातमिवात्मानं मन्यमानश्चुकोपः अभूतपूर्वः सहसा श्रोत्रिभ्यामर्दितात्मना ब्राह्मणं प्रत्यभूद्ब्रह्मन् मत्सरो मन्युरेव च स तु ब्रह्मऋषिरंसे गताशमुरुगं रुषा विनिर्गच्छन्धनुष्कोट्या निधायो पुरमागमत् एष किं निवृताशेष करणो मीलते क्षणः मृषा समाधिराहोऽस्वित् किं नु स्याच्छत्र बन्धुभिः तस्य पुत्रोति तेजस्वी विहरन् बालकोर्भकैः राज्ञाघं प्रापितं तातं श्रुत्वा तत्रेदमब्रवीत् अहो अधर्मः पालानां पीवूणां बलिभुजामिव स्वामिन्यघं यदधाशानां द्वारपानां सुनामिव ब्राह्मणः क्षत्रबन्धुर्ः द्वारपालो निरूपितः स कथं तद्ग्रहेद्वास्थः स भाण्डं भोक्तुमर्हति कृष्णे गते भगवति शास्तर्योत्पथगामिनां तद्भिन्नसेतु नद्याहं साष्मि पश्यत मे बलम् इत्युक्त्वा रोषताम्राख्यो वयस्या नृशिवालकः कौशिक्याप उपस्पृश्य वाग्वज्रं विसर्जः इति लङ्घितमर्यादं तक्षकसप्तमेहनीं दंश्यति स्म कुलाङ्गारं चोदितो मे ततद्रुहं ततो भीत्याश्रमं बालो गले सर्पकलेवरं पितरं वीक्ष्य दुःखार्तो मुक्तकण्ठोरुरोदः स वा आङ्गिरशो ब्रह्मन् श्रुत्वा श्रुतविलापनम् उन्मील्य शनिकैर्नेत्रे दृष्ट्वा स्वांसे मृतोरगं विसृज्य पुत्रं पप्रच्छ वस्य कस्माद्धिरोदिषि केन वा ते उपकृतो मित्युक्तस्य न्यवेदयत् निशाम्य सप्तमतदर्हं नरेन्द्रं सभ्रामणो नात्मजमभ्यनन्दत् अहो वताङ्घो महदज्ञते कृतो मल्पीयसे द्रोः उरुर्दमुधृतः न वै नभृनर्देवं पराख्यं सम्मातुमर्हस्य विपक्वबुद्धे यत्तेजसा दुर्विसहेण गुप्ता विन्दन्ति भद्राण्यकुतो भयाः प्रजाः अलक्ष्यमाणे नरदेवनाम्नि रथाङ्गपाणा वयमङ्गलोकः तदा हि चौरप्रचुरो विनङ्क्ष्य त्यरक्ष्यमाणो विवरूतवत्क्षणात्।
तदध्यनः पापमुपेत्यनन्वयम् यन्नष्टनाथस्य वसोर्विलुम्पकात् परस्परं घ्रन्ति सपन्ति वृञ्चते पशून् स्त्रियोर्थान् पुरुदस्य भोजनाः तदार्यौ धर्मस्य विलीयते नृणाम् वर्णाश्रमाचार्युतस्त्रयीमयः ततोऽर्थकामाभिनिवेशितात्मनां शूनां कपीनामिव वर्णशङ्करः धर्मपालो नरपतिः स तु सम्राट् वृहक्ष्रवाः साक्षान्महाभागवतो राजर्षर्है मेधयान् श्रोत्रेश्रमयुतो दीनो नैवास्मच्चापमर्हति अपापेषु स्वभृत्येषु वाले नापक्कबुद्धिना पापं कृतं तद् भगवान् सर्वात्मा क्षन्तुमर्हति तिरस्कृता विप्रलब्धाः सप्ताः क्षिप्ता हता अपि नास्य तत्प्रतिकुर्वन्ति तद्भक्ताः प्रभवोपहि इति पुत्रकृताघेनो सोऽनुतप्तो महामुनिः स्वयं विप्रकृतो राज्ञा नैवाघं तदचिन्तयत् प्रायशः साधवो लोके परैर्द्वन्द्वेषु योजिताः न्यव्यथन्ति न हृष्यन्ति यत् आत्मा गुणाश्रयाः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे विप्रशापोपलम्भनं नाम अष्टादशोऽध्यायः। अथैकोनविंशोऽध्यायः। सूत उवाच महीपतिस्त्वथ तत्कर्म गर्ह्यं विचिन्तयन्नात्मकृतं सुदुर्मनाः अहो मया नीचमनार्यवत्कृतं निरागसि ब्रह्मणि गूढतेजसि ध्रुवं ततो मे कृतदेवहेलनात् दुरत्ययं व्यसनं नातिदीर्घात् तदस्तु कामं त्वघनिष्कृताय मे यथा न कुर्यां पुनरेव मद्धा अद्यैव राज्यं बलमृद्धकोशं प्रकोपितब्रह्मकुलानलो मे दहत्वभद्रस्य पुनर्न मे भूत् पापीयसीधीर्द्विजदेवगोभ्यः सचिन्तयन्निथमथाशृणोदि यथा मुनेः सुतोक्तो निर्यतिस्तक्षकाख्यः स साधु मेनेन चिरेण तक्षका नलं प्रसक्तस्य विरक्तिकारणम् अथो विहायेयममुं च लोकं विमर्शितौ हेयतया पुरस्तात् कृष्णाङ्घ्रिसेवामधिमन्यमान उपाविशत्प्रायममर्त्य नद्यां या वै लसच्छ्रीतुलसी विमिश्र कृष्णाङ्घ्रिरेण्वभ्यधिकाम्बुनेत्री पुनातिलोकानुभयत्र शेषान् कस्तां न सेवेतमरिष्यमाणः इति व्यवच्छिद्य स पाण्डवेयः प्रायोपवेशं प्रति विष्णुपद्यां दध्यौ मुकुन्दाङ्घ्रिमनन्यभावो मुनिव्रतो मुक्तसमस्तसङ्गः तत्रोपजग्मुर्भुवनं पुनाना महानुभावा मुनयः सशिष्याः प्रायेण तीर्थाभिगमापदेशैः स्वयं हि तीर्थानि पुनन्ति सन्तः अत्रिर्वसिष्ठश्च्यवनः शरद्वा नरिष्टनेमिर्भृगुरङ्गिराश्च पराशरोगाधिसुतोऽथ राम उतथ्य इन्द्रप्रमदेध्मवाहौ मेधातिथिर्देवल आर्ष्टिषेणो भारद्वाजो गौतमः पिप्पलादः मैत्रेय और्वः कवशः कुम्भयोनिर्द्वैपायनो भगवान्नारदश्च अन्ये च देवर्षि ब्रह्मर्षिवर्या राजर्षिवर्या अरुणादयश्च नानाऋषेयप्रवरान् समेता नभ्यर्च्य राजा शिरसा ववन्दे सुखोपविष्टेष्वथ तेषु भूयः कृतप्रणामः स्वचिकीर्षितं यत्
विज्ञापयामास विविक्तचेता उपस्थितोऽग्रेऽभिगृहीत पाणिः। राजोवाच अहो वयं धन्यतमान् नृपाणां महत्तमानुग्रहणीयशीलाः राज्ञां कुलं ब्राह्मणपादशौचाद् दूराद् विसृष्टं बत गर्ह्यकर्म तस्यैव मेघस्य परावरेषु व्यासक्तचित्तस्य गृहेष्वभीक्षणं निर्वेदमूलो द्विजशापरूपो यत्र प्रसक्तो भयमाशु धत्ते तमोपयातं प्रतियन्तु विप्रा गंगा च देवी धृतचित्तमीशे द्विजोपसृष्टः कुहकस्तक्षको वा दशत्वलं गायत विष्णुगाथाः पुनश्च भूयाद्भगवत्यनन्ते रतिः प्रसङ्गश्च तदाश्रयेषु महत्सु यामुपयामि सृष्टिं मैत्र्यस्तु सर्वत्र नमो द्विजेभ्यः। इति स्म राजाध्यवसाय युक्तः प्राचीनमूलेषु कुशेषु धीरः उदङ्मुखो दक्षिणकूल आस्ते समुद्रपत्न्याः स्वसुतन्यस्तु भारः एवं च तस्मिन्नरदेवदेवे प्रायोपविष्टे दिवि देवसङ्घाः प्रशस्य भूमौ व्यकिरन् प्रसूनैर्मुदा मुहुर्दुन्दुभयश्च नेदुः। महर्षयो वै समुपागताये प्रशस्य साध्वित्यनुमोदमानाः ऊचुः प्रजानुग्रहशीलसारा यदुत्तमश्लोकगुणाभिरूपम् न वा इदं राजर्षिवर्यचित्रं भवत्सु कृष्णं समनुब्रतेषु येध्यासनं राजकिरीटजुष्टं सद्यो जहुर्भगवत्पार्श्वकामाः सर्वे वयं तावदिहास्महेद्य कलेवरं यावदसौ विहाय लोकं परं विरजस्कं विशोकं यास्यत्ययं भागवत प्रधानः। आश्रुत्य तद्दृशिगणस्य वचः परीक्षित समं मधुच्युद्गुरुचाव्यलीकम् आभाषतैनानभिनन्द्य युक्तान् शुश्रूषमाणश्चरितानि विष्णोः। समागताः सर्वत एव सर्वे वेदा यथा मूर्तिधरास्त्रिपृष्ठे नेहाथवामुत्र च कश्चनार्थ ऋते परानुग्रहमात्मशीलम् ततश्च वः प्रच्छ्यमिमं विपृच्छे विश्रभ्य विप्रा इति कृत्यतायां सर्वात्मना म्रियमाणैश्च कृत्यं शुद्धं च तत्रामृषताभियुक्ताः। तत्राभवद्भगवान् व्यासपुत्रो यदृच्छया गामटमानोऽनपेक्षः अलक्षलिङ्गो निजलाभतुष्टो वृतश्च बालैरवधूतवेषः तं द्व्यष्टवर्षं सुकुमारपाद करोरुबाह्वंसकपोलगात्रं चार्वायताक्षोन्न सतुल्यकर्ण शुभ्रवाननं कम्बुसुजातकण्ठम् निगूढजत्रुं प्रथुतुङ्गवक्षस मावर्तनाभिं वलिवल्गूदरञ्च दिगम्बरं वक्त्रविकीर्णकेशं प्रलम्बबाहुं स्वमरोत्तमाभं श्यामं सदापीच्यवयोऽङ्गुलक्ष्म्या स्त्रीणां मनोज्ञं रुचिरस्मितेन प्रत्युत्थितास्ते मुनयः स्वासनेभ्यस्तल्लक्षणज्ञा अपि गूढवर्चसं स विष्णुरातोतिथय आगताय तस्मै सपर्यां शिरसा जहार ततो निवृत्ता हि अबुधाः स्त्रियोर्भका महासने सोपविवेश पूजितः। स संव्रतस्तत्र महान् महीयसां ब्रह्मर्षि राजर्षि देवर्षि संघैः
व्यरोचतालं भगवान् यथेन्दुर् ग्रहर्क्षतारानिकरैः परीतः प्रशान्तमासीनमकुण्ठमेधसं मुनिं नृपो भागवतोऽभ्युपेत्य प्रणम्य मूर्धना वहितः कृताञ्जलिर्नत्वा गिरासूनृतयान्वपृच्छत्। परीक्षिदुवाच अहो अद्य वयं ब्रह्मन् सत्सेव्याः क्षत्रबन्धवः कृपयातिथिरूपेण भवद्भिस्तीर्थकाः कृताः येषां संस्मरणात् पुंसां सद्यः शुध्यन्ति वै गृहाः किं पुनर्दर्शनस्पर्श पादशौचासनादिभिः सान्निध्यात्ते महायोगिन् पातकानि महान्त्यपि सद्यो नश्यन्ति वै पुंसां विष्णोरिवसुरेतराः अपि मे भगवान् प्रीतः कृष्णः पाण्डुसुतप्रियः पैतृष्वसेयप्रीत्यर्थं तद्गोत्रस्यात् बान्धवः अन्यथा ते व्यक्तगतेर्दर्शनं नः कथं नृणां नितरां म्रियमाणानां संसिद्धस्य वनीयसः। अत पृच्छामि संसिद्धिं योगिनां परमं गुरुं पुरुषस्येह यत्कार्यं म्रियमाणस्य सर्वथा यच्छ्रोतव्यमथो जप्यं यत्कर्तव्यं नृभिः प्रभो स्मर्तव्यं भजनीयं वा ब्रूहि यद्वा विपर्ययम्। नूनं भगवतो ब्रह्मन् गृहेषु गृहमेधिनां न लक्ष्यते हि अवस्थानमपि गोदोहनं क्वचित्। सूत उवाच एवमाभाषितपृष्टः सराज्ञाश्लक्ष्णया गिरा प्रत्यभाषत धर्मज्ञो भगवान् बादरायणिः। इति श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्र्यां पारमहंस्यां संहितायां प्रथमस्कन्धे शुकागमनं नामैकोनविंशोऽध्यायः। ओम नमो भगवते वासुदेवाय। द्वितीयस्कन्धः प्रथमोऽध्यायः। श्रीशुक उवाच वरीयाने सति प्रश्नः कृतो लोकहितं नृप आत्मविसम्मतः पुंसां श्रोतव्यादिषु यः परः श्रोतव्यादीन् राजेन्द्र नृणां सन्ति सहस्रशः अपश्यतामात्मतत्त्वं गृहेषु गृहमेदिनां निद्रया हीयते नक्तं व्यवायेन च वा वयः दिवा चार्ते हया राजन् कुटुम्बवर्णेन वा देहापत्यकलत्रादि स्वात्मसैन्ये स्वसस्वपि तेषां प्रमत्तो निधनं पश्यन्नपि न पश्यति। तस्माद् भारत सर्वात्मा भगवान् ईश्वरो हरिः श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यच्चेक्षताभयम् एतावान् साङ्ख्ययोगाभ्यां स्वधर्मपरिनिष्ठया जन्मलाभः परः पुंसा मन्ते नारायणस्मृतिः। प्रायेण मुनयो राजन् निवृत्ता विदिषेदतः नैर्गुण्यस्थारमन्ते स्म गुणानुकथने हरिः। इदं भागवतं नाम पुराणं ब्रह्मसंमितम् अधीतवान् द्वापरादौ पितुर्द्वैपायनादहं परिनिष्ठितोऽपि नैर्गुण्य उत्तमश्लोकलीलया ग्रहीतचेता राजर्षे आख्यानं यदधीतवान् तदहं तेऽभिधास्यामि महापौरुषिको भवान् यस्य श्रद्धदतामाशु शान्मुकुन्दी मतिः सति एतन्निर्विद्यमानाना मिथ्यतामकुतो भयं योगिनां नृपनिर्णीतं हरिर्नामानुकीर्तनं किं प्रमत्तस्य बहुवि परोक्षैर्हायनैरिह वरं मुहूर्तं विदितम्
घटित श्रेयसी यतः खड्वांगो नाम राजर्षिर् ज्ञात्वी यत्तामिहायुषः मुहूर्तात् सर्वमुत्सृज्य गतवान् वयं हरिं तवाप्य तर्हि कौरव्य सप्ताहं जीवितावधिः उपकल्पयतः सर्वं तावद्यस्साम्परायिकम् अन्तकाले तु पुरुष आगते गतसाध्वशः छिन्द्यादसङ्गशस्त्रेण स्पृहां देहेनु ये च तं ग्रहात् प्रव्रजितो धीरः पुण्यतीर्थजलाप्लुतः शुचौ विविक्त आसीनो विधिवत्कल्पिताशने अभ्यसेन्मनसा शुद्धं त्रिविद्ब्रह्माक्षरं परं मनो यच्छिज्जितस्वासु ब्रह्मबीजमविस्मरन् नियच्छिद्विषयेभ्योक्षान् मनसा बुद्धिसारथिः मनः कर्म विराक्षिप्तं स्वार्थे धारयिद्धिया तत्रैकावयवं ध्याये दभ्युच्छिन्नेन चेतसा मनोनिर्विषयं युक्त्वा ततः किञ्चन न स्मरेत् पदं तत्परमं विष्णुर्मनो यत्र प्रसीदति रजः तमोभ्यामाक्षिप्तं विमूढं मन आत्मनः यच्छेधारणया धीरो हन्ति या तत्कृतं मलं यस्यां सन्धार्यमाणायां योगिनो भक्तिलक्षणः आशु सम्पद्यते योग आश्रयं भद्रमीक्षतः राजोवाच यथा सन्धार्यते ब्रह्मन् धारणायत्त सम्मता यादृशी वा हरेदाशु पुरुषस्य मनोमलं श्रीशुक उवाच जितासनो जितस्वासु जितसङ्गो जितेन्द्रियः स्थूले भगवतो रूपे मनः सन्धारयिद्धिया विशेषस्तस्य देहोऽयं स्थविष्टश्च स्थवीयशां यत्रेदं दृश्यते विश्वं भूतं भव्यं भवच्च सत् आण्डकोशे शरीरेऽस्मिन् सप्तावरणसंयुते वैराज पुरुषो योऽसौ भगवान् धारणाश्रयः पातालमेतस्य हि पादमूलं पठन्ति पार्श्वप्रपदीरसातलं महातलं विश्वसयोथ गुल्पौ तलातलं वै पुरुषस्य जङ्घे द्विजाननीषुतलं विश्वमूर्ते रुरुद्वयं वितलं चातलं च महीतलं तज्जगनं महीपते नवस्थलं नाभिसरु गृणन्ति उरस्थलं ज्योतिरनीकमश्च ग्रीवामुहर्वदनमयी जनुष्य तपोरराटीं विदुरादिपुंसः सत्यं तु शीर्षाणि सहस्रशीर्षः इन्दादयो वाहव आहुरुस्रः कर्णोदिसहस्रोत्तममुष्य शब्दः नासत्यदस्त्रौ परमस्य नासे राणोश्च गन्धो मुखमग्निरिद्धः द्यौरक्षणी चक्षुरभूत्पतङ्गः पक्ष्माणि विष्णोरहणि उवेच तद्ब्रूविजिम्बः परमेष्टिदिष्ण्य मापुष्य तालुरस एव जिह्वा छन्दांशनन्तश्च शिरो गणन्ति दंष्टायमश्निः कलाद्वियानि हासो जनोन्मादकरी च माया दुरन्तसर्गो यदपाङ्गमोक्षः वीडुत्तरुष्टोधर एव लोभो धर्मस्तनुधर्मपथोश्च पृष्ठं कस्तस्य मेड्रिं विसृणौ च मित्रौ कुक्षिः समुद्रा गिरयोस्थसङ्गः नद्योस्तता नाड्योऽथ तनूरुहाणि महीरुहा विश्वतनुर्नृपेन्द्र अनन्तवीर्यः स्वसितं मातरिस्वा गतिर्वयः कर्म गुणप्रवाह ईशश्च केशान् विदरम्बवाहन् वासस्तु संज्ञं कुर्वर्य भूम्नः अव्यक्तमाहुर्हृदयं मनश्च स चन्द्रमः सर्वविकारकोशः विज्ञानशक्तिं महिमामनन्ति सर्वात्मनोऽन्तः करणं गिरित्रम् अश्वासतर्युष्ट गजानखानि सर्वे मृगापशवस्रोणि देशे वयांसि तद्व्याकरणं विचित्रं मनुर्मनीषा मनुजो निवासः गन्धर्वविद्याधरचारणावसरः
सुरस्मृतिरसुरानी कबीर्यः ब्रह्माननं छत्रभुजो महात्मा विडूरुरंग्री शतकृष्णवर्णः नानाभिधाभीज्यगणोपपन्नो दिव्यात्मककर्मवितानयोगः इयान् सावीश्वरविग्रहस्य यः सन्निवेशः कथितो मया ते सन्धार्यतेऽस्मिन् वपुषि स्थविष्टे मनः स्वबुद्ध्या नयतोऽस्ति किञ्चित् स सर्वधीवृत्यनुभूतशर्व आत्मा यथा स्वप्नजनेच्छितैकः तं सत्यमानन्दनिधिं भजेत नान्यत्र सज्जेत् यत् आत्मपातः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्दे महापुरुषसंस्थानुवर्णने प्रथमोऽध्यायः अथ द्वितीयोऽध्यायः श्रीशुक उवाच एवं पुराधारणयात्मयोनिर्नष्टां स्मृतिं प्रत्यवरुध्य तुष्टात् तथा ससर्जेदमोघदृष्टिर्यथाप्ययात्प्राग्व्यवसाय बुद्धिः शाब्दस्य हि ब्रह्मण एष पन्था यन्नामभिर्ध्यायति धीरपार्थैः परिभ्रमंस्तत्र न विन्दतीर्थान् मायामयैवासनया शयानः अतः कविर्नाम सुयावदर्थः स्यादप्रमत्तो व्यवसाय बुद्धिः सिद्धिन्यतार्थे नयति तत्र परिश्रमं तत्र समीक्षमाणः सत्यां क्षितौ किं कसिपुः प्रयासैर्बाहौ स्वशुद्धेह्युपवर्हणै किं सत्यञ्जलौ किं पुरुधान्नपात्र्या दिगवल्कलादौ सति किं दुकूलै चीराणि किं पथि न सन्ति दिशन्ति भिक्षां नैवाङ्घ्रिपः परिभृतः सरितोऽप्यशोष्यन् रुद्धा गुहा किमजितोऽवतिनोपसन्नान् कस्माद्भजन्ति कवयो धनदुर्मदान्धान् एवं स्वचित्ते स्वत एव सिद्ध आत्मा प्रियोऽर्थो भगवानन्तः तं निर्वृतो नियतार्थो भजेत संसारहेतु परमश्च यत्र कस्तां त्वनादृत्य परानुचिन्ता मृते पशून सतीं न मयुञ्जात् पश्यञ्जनं पतितं वैतरण्यां स्वकर्मजान् परितापाञ्जुषाळं केचित् स्वदेहान्तर्हृदयावकाशे प्रादेशमात्रं पुरुषं वसन्तं चतुर्भुजं कञ्जिरथाङ्गशङ्ख गदाधरं धारणया स्मरन्ति प्रसन्नवक्त्रं नलिनायते क्षणम् कदम्बकिञ्जल्कपिशङ्गवाससं लसन्महारत्नहिरणमयाङ्गदं स्फुरन्महारत्नकिरीटकुण्डलम् उन्निदृहृत्पङ्कजकर्णिकालये योगेश्वरास्थापिदपादपल्लवं श्रीलक्ष्मणं कौस्तुभरत्नकन्धर ममलानलक्ष्म्या वनमालयाचितम् विभूषितं मेखलयाङ्गुलीयकैर्महाधनैर्नूपुरकङ्कणादिभिः स्निग्धामलाकुञ्जितनीलकुन्तलैर्विरोचमानाननहासपेशलम् अदीनलीलाहतिते क्षणोल्लसद् भ्रूभङ्गसं सूचितभूर्यनुग्रहम् ईक्षेतचिन्तामयमेन मीश्वरं यावन्मनोधारणयावतिष्ठते एकैकशृङ्गानिधियानुभावयेत् पादादियावद्धसितं गदाभृतः जितं जितं स्थानमपुह्यधारयेत् परं परं शोध्यति धीर्यथा यथा यावन्न जायेत परावरेऽस्मिन् विश्वेश्वरे दृष्टरिभक्तियोगः तावस्थवीयः पुरुषस्य रूपं क्रियावसाने प्रयत स्मरेत स्थिरं सुखं चासनमाश्रितो यतिर्
यदा जिहासूरिमङ्गलोकं काले च देशे च मनो न सज्जयेत् प्राणान् यच्छेन्मनसा जितासुः मनः स्वबुद्ध्या मलया नियम्य क्षेत्रज्ञ एतां निनयेत् तमात्मनि आत्मानमात्मन्यवरुध्य धीरो लब्धोपशान्तिर्विरमेत् कृत्यात् न यत्र कालो निमिषां परः प्रभुः कुतो नु देवा जगतां य ईशिरे न यत्र सत्त्वं न रजस्तमश्च न वै विकारो न महान् प्रधानम् परं पदं वैष्णवमामनन्ति तत् यन्नेति नेतीत्यतदुःसृक्षवः विसृज्य दौरात्म्यमनन्यसौहृदा हृदोपगुह्यार्ह पदं पदे पदे इत्थं मुनिस्तु परमेद्व्यवस्थितो विज्ञानद्रग्वीर्यसुरन्धिताशयः स्वपार्ष्णनापीड्यगुदं ततो निलं स्थानेषु षट्स्थून्यमये जितक्लमः नाभ्यां स्थितं हृद्यधिरोप्य तस्मा दुदानगत्योरसितं नयेन्मुनिः ततोऽनुसन्धाय धिया मनस्वी स्वतालुमूलं शनकैर्नयेत तस्माद्भ्रुवोरन्तरमुन्नयेत निरुद्धसप्तायतनो नपेक्षः स्थित्वा मुहूर्तार्धमकण्ठदृष्टिर्निर्विद्यमूर्धन् विसृजेत् परं गतः यदि प्रयास्यन्द्रपपारमेष्ठ्यं वैह्यायसानामुत यद्विहारम् अष्टाधिपत्यं गुणसन्निवाये सहैव गच्छेन्मनसेन्द्रियैश्च योगेश्वराणां गतिमाहुरन्तर्वहिस्त्रिलोक्या पवनान्तरात्मनां न कर्मभिस्तां गतिमाप्नुवन्ति विद्यातपोयोगसमाधिभाजां वैश्वानरं याति विहाय सा गतः सुषुम्णया ब्रह्मपथे न शोचिषा विधूतकल्कोऽथ हरेरुदस्तात् प्रयाति चक्रं नृपशै सुमारं तद्विश्वनाभिं त्वतिवर्त्य विष्णोः अणीयसा विरजेनात्मनैकः नमस्कृतं ब्रह्मविदामुपैति कल्पायुषो यद्विबुधारमन्ते अथो अनन्तस्य मुखानलेन दन्दह्यमानं स निरीक्ष विश्वं निर्याति सिद्धेश्वरजुष्टधिष्ण्यं यद्वै परार्ध्यं तदुपारमेष्ठ्यं न यत्र शोको न जरा न मृत्युर्नार्तिर्न चोद्वेगरिते कुतश्चेत् यच्चित्ततोदः कृपया निदं विदां दुरन्तदुःखप्रभवानुदर्शनात् ततो विशेषं प्रतिपद्य निर्भयः तेनात्मनापो नलमूर्तिरत्वरन् ज्योतिर्मयो वायुमुपेत्य काले वायवात्मनाखं बृहदात्मलिङ्गं घ्राणेन गन्धं रसनेन वैरसं रूपं तु दृष्ट्या श्वसनं त्वचैव श्रोत्रेण चोपेत्य नभो गुणत्वं प्राणेन चाकूतिमुपैति योगी स भूतसूक्ष्मेन्द्रियसन्निकर्षं मनोमयं देवमयं विकार्यं संसाद्यगत्या सहते न याति विज्ञानतत्त्वं गुणसन्निरोधं तेनात्मनात्मानमुपैति शान्त मानन्दमानन्दमयो वसाने एतां गतिं भागवतीं गतो यः स वै पुनर्नेह विसज्जतेऽङ्ग एते स्रतीते नृपवेदगीते त्वयाभिपृष्टे हसताचने च ये वै पुरा ब्रह्मण आह पृष्ट आराधितो भगवान् वासुदेवः नहि यतोऽन्यशिवः पन्था विशतः संस्मृता विह वासुदेवे भगवति भक्तियोगो यतो भवेत् भगवान् ब्रह्मकात्स्नेन तिरन्वीक्ष्य मनीषया त
तदवध्यस्य कूटस्थो रतिरात्मन् यतो भवेत्। भगवान् सर्वभूतेषु लक्षितः स्वात्मना हरिः, दृश्यैर्बुद्ध्यादिभिर्दृष्टा लक्षणैरनुमापकैः। तस्मात् सर्वात्मना राजन् हरिः सर्वत्र सर्वदा, श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यो भगवान् नृणाम्। पिबन्ति ये भगवत आत्मनः सताम् कथामृतं श्रवणपुटेषु संभृतं, पुनन्ति ते विषयविदूषिताशयं, व्रजन्ति तच्चरणसरोरुहान्तिकम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे पुरुषसंस्थावर्णनं नाम द्वितीयोऽध्यायः। अथ तृतीयोऽध्यायः। श्रीशुक उवाच, एवमेतन्निगदितं पृष्टवान् यद्भवान् मम, नृणां यन्म्रियमाणानां मनुष्येषु मनीषिणां। ब्रह्मवर्चसकामस्तु यजेत ब्रह्मणस्पतिम्, इन्द्रमिन्द्रियकामस्तु प्रजः कामः प्रजापतीन्, देवीं मायां तु श्रीकामस् तेजस्कामो विवावशुं, वसुकामो वसून् रुद्रान्, वीर्यकामोऽथ वीर्यवान्, अन्नाद्यकामस्त्वदितिं, स्वर्गकामोदितिः सुतान्, विश्वान् देवान् राज्यकामः, साध्यान् संसाधको विशाम्, आयुष्कामोऽश्विनौ देवौ, पुष्टिकाम इलां यजेत्। प्रतिष्ठाः कामः पुरुषो रोदसीलोकमातरौ, रूपाभिकामो गन्धर्वान्, स्त्रीकामोऽप्सर उर्वशीम्, आधिपत्यकामः सर्वेषां, यजेत परमेष्ठिनं, यज्ञं यजेद्यशस्कामः, कोशकामः प्रचेतसं, विद्याकामस्तु गिरिशं, दाम्पत्यार्थ उमांशतीं, धर्मार्थ उत्तमश्लोकं, तन्तून् तन्मन् पितृञ्ययेत्। रक्षाकामः पुण्यजना, नोजस्कामो मरुद्गणान्, राज्यकामो मनून् देवान्, निरृतिं तु विचरन्ययेत्। कामकामो ययेत् सोम, मकामः पुरुषं परम्, अकामः सर्वकामो वा मोक्षकाम उदारदिः। तीव्रेण भक्तियोगेण यजेत पुरुषं परम्, एतावानेव यजिता मिह निःश्रेयसोदयः। भगवत्यचलो भावो यद्भागवतसङ्गतः, ज्ञानं यदा प्रतिनिवृत्तगुणोर्मिचक्र, मात्मप्रसाद उत यत्र गुणेष्वसङ्गः, कैवल्यसम्मतपतस्त्वथ भक्तियोगः। को निर्वृतो हरिकथा श्रुतिं न कुर्यात्। शौनक उवाच, इत्यभिव्यारितं राजा निशम्य भरतर्षभः, कमन्यत् पृष्टवान् भूयो वैयासकिमृषिं कविम्, एतच्छुश्रूषतां विद्वन् सूतनोऽर्हसि भासितुं, कथा हरिकथोदर्कः सतां शुसदसि ध्रुवं, स वै भागवतो राजा पाण्डवीयो महारथः, बालक्रीडनकैः क्रीडन् कृष्णक्रीडां य आददे, वैयासकिश्च भगवान् वासुदेवपरायणः, उरुगाय गुणोदारः सतां शुर्हि समागमे, आयुर्हरति वै पुंसा मुद्यन्नस्तं च यन्नसौ, तस्यर्ते यच्छणो नीत उत्तमश्लोकवार्तया, तर्वः किं न जीवन्ति वस्त्रः किं न स्वसन्त्युत, न खादन्ति न मेहन्ति किं ग्राम पशवोपरि, स्रविड्वराहोष्ठखरैः संस्तुतः पुरसप्पशुः, न यत्कर्णपथोपेतो जातु नाम गदाग्रजः, बिलेवतोरुक्रमविक्रमान्ये न शृण्वतः कर्णपुटे नरस्य, जीवासतीदार्दुरिके वसूत
न चोपगायत्युर्गाय गाथाः बारह परम पट्ट किरीटजुष्ट मप्युत्तमांगं ननमीन्मुकुंदं शावौ करौ नो कुरतस्स पर्यां हरिलसत्कांचन कंकलौ वा बरहायितीते नयने नराणां लिंगानि विष्णुर्न निरीक्षतो ये पादौ निर्णांतौ द्रुमजन्म भायौ क्षेत्राणि नानुव्यजतो हरिर्यौ जीवंछवो भागवतांग्रिरेणुं न जातु मर्त्यो विलवेतयस्तु श्रीविष्णुपद्या मनुजस्तु लश्यः स्वसंछवो यस्तु न वेदगन्नं तदस्मसारं हृदयं वतेदं यद्ग्रह्यमाणैर्हरिनामधेयैः न विक्रियेताथ यदा विकारो नेत्रे जलं गात्ररुहे सुहर्षः अथा विदेह्यङ्गमनोनुकूलं प्रवाससे भागवतप्रदानः यदाह वैया सकिरात्मविद्या विशारदो नृपतिं साधु पृष्टः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्दे तृतीयोऽध्यायः। अथ चतुर्थोऽध्यायः। सूत उवाच वैयासकेरिति वच तत्त्वनिश्चयमात्मनः उपधार्य मतिं कृष्णे औत्तरेयः सतीं व्यधात् आत्मजाया सुतागारो वसो द्रवणबन्धुषु राज्ये चाविकले नित्यं विरूढां ममतां जहौ पापृच्छ्य चेममेवार्थं यन्मां पृच्छति सत्तमाः कृष्णानुभावश्रवणे श्रद्धधानो महामनाः संस्थां विज्ञाय सन्न्यस्य कर्म त्रैवर्गिकञ्चयत् वासुदेवे भगवति आत्मभावं दृढं गतः राजोवाच समीचीनं वचो ब्रह्मन् सर्वज्ञस्य तवा नघो तमो विशीर्यते मह्यं हरिः कथयतः कथां भूय एव विवेशामि भगवानात्ममायया यथेदं सृजते विश्वं दुर्विभाव्यमधीश्वरैः यथा गोपायति विभुर्यथा संयच्छते पुनः यां यां शक्तिमुपाश्रित्य पुरुशक्तिः परः पुमान् आत्मानं क्रीडयन् क्रीडन् करोति विकरोति च नूनं भगवतो ब्रह्मन् हरेरद्भुतकर्मणः दुर्विभाव्यमिवाभाति कविभिश्चापि चेष्टितं यथा गुणांस्तु प्रकृतिर्युगपत्क्रमसोऽपि वा विवर्ति भूरिसस्त्वेकः कुर्वन् कर्माणि जन्मभिः विचिकित्स्यतमे तन्मे ब्रवीतु भगवन् यथा शाब्दे ब्रह्मणि निष्णातः परस्मैश्च भवान् खलु। सूत उवाच इत्युपामन्त्रितो राज्ञा गुणानुकथने हरेः हृषीकेशमनुस्मृत्य प्रतिवक्तुं प्रचक्रमे। श्रीशुक उवाच नमः परस्मै पुरुषाय भूयसे सदोद्भवस्थानि निरोधलीलया गृहीतसकृत्रतयाय देहिनाम् अन्तर्भवायानुपलक्ष्य वर्त्मने भूयो नमः सद्व्रजनच्छिदे सता मसंभवायाखिलसत्त्वमूर्तये पुंसां पुनः पारमहंस आश्रमे व्यवस्थितानां मनुमृग्यदासुषे नमो नमस्ते तृषभाय सात्वतां
विदूर काष्ठाय मुहुक्कु योगिनां निरस्त साम्याति सयेन राधसा स्वधामनि ब्रह्मणि रंशते नमः यत् कीर्तनं यत् स्मरणं यदीक्ष्मणं यद् वन्दनं यत् श्रवणं यदर्हणं लोकस्य सद्यो विदुनोति कल्मषं तस्मै सुभद्रस्रवसे नमो नमः विचक्षणाय चरणोपसादनात् संगं विदस्यो भयतोन्तरात्मनः विन्दन्ति हि ब्रह्म गतिं गतक्लमास् तस्मै सुभद्रस्रवसे नमो नमः तपस्विनो दानपरा यशस्विनो मनस्विनो मन्त्रविदस्सु मङ्गलाः क्षेमं न विन्दन्ति विना यदर्पणं तस्मै सुभद्रस्रवसे नमो नमः किरात हूडान्ध्र पुलिन्द पुल्कषा आभीरकङ्का यवनः खसादयः येने च पापा यदुपाश्रयाश्रयाः शोध्यन्ति तस्मै प्रभविष्णवे नमः स एष आत्मात्मवतामधीश्वरस्त्रयीमयो धर्ममयस्तपोमयः गतव्यलीकैरजशङ्करादिभिर्वितर्क्यलिङ्गो भगवान् प्रसीदताम् श्रियः पतिर्यज्ञपतिः प्रजापतिर् धियां पतिर्लोकपतिर्धरापतिः पतिर्गतेश्चान्धकवृष्णिसात्वतां प्रसीदतां मे भगवान् सतां पतिः यद्र्यङ्ग्यविद्यानसमाधिधौतया धियानुपश्यन्ति हि तत्त्वमात्मनः वदन्ति चैतत्कवयो यथारुचं स मे मुकुन्दो भगवान् प्रसीदतां प्रचोदिता येन पुरा सरस्वती वितन्वताजस्य सतीं स्मृतिं हृदि स्वलक्षणा प्रादुर्भूत् किलास्यतः स मे ऋषीणां ऋषभ प्रसीदतां भूतैर्महद्भिर्य इमः पुरो विभुर् निर्मायसेते यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोलङ्कसीष्टो भगवान् वचांसि मे नमस्तस्मै भगवते वासुदेवाय वेधसे पपुरज्ञानमयं सौम्या यन्मुखाम्बुरुहासवम् एतदेवात्मभूराजन् नारदाय विपृच्छते वेदगर्भोऽभ्यधाः साक्षात् यदाहो हरिरात्मनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे चतुर्थोऽध्यायः अथ पञ्चमोऽध्यायः नारद उवाच देवदेव नमस्तेस्तु भूतभावनपूर्वज तद्विजानीहि यज्ञान आत्मतत्त्वनिदर्शनं यद्रूपं यदधिष्ठानं यतस्रष्टमिदं प्रभो यत्संस्थं यत्परं यच्च तत्तत्त्वं वद तत्त्वतः सर्वं ह्येतद्भवान् वेद भूतभव्यभवत्प्रभुः करामलकवद्विश्वं विज्ञानावसितं तव यद्विज्ञानो यदाधारो यत्परस्त्वं यदात्मकः एकः सृजसि भूतानि भूतैरेवात्ममायया आत्मन् भावयसे तानि न पराभावयन् स्वयम् आत्मशक्तिमवष्टभ्य ऊर्णनाभिरिवाक्लमः नाहं वेद परं ह्यस्मिन्नापरं न समं विभो नामरूपगुणैर्भाव्यं सदसत्किञ्चिदन्यतः स भवानचरद्घोरं यत्तपः सुसमाहितः तेन खेदयसेनस्त्वं
पराशंकां प्रयच्छसि एतन्मे पृच्छतः सर्वं सर्वज्ञ सकलेश्वर विजानीहि यथैवेद महं बुद्धेनुशासितः ब्रह्मोवाच सम्यक् कारुणिकस्येदं वत्सते विचिकित्सितम् यदहं चोदितः सौम्य भगवद्वीर्यदर्शने नानृतं तव तच्चापि यथा मां प्रब्रवीषि भोः अविज्ञाय परं मत्त एतावत्त्वं यतो हि मे येन स्वरोचिषा विश्वं रोचितं रोचयाम्यहं यथार्कोऽग्निर्यथा सोमो यथर्क्षग्रहतारकाः तस्मै नमो भगवते वासुदेवाय धीमहि यन्मायया दुर्जयया मां ब्रुवन्ति जगद्गुरुं विलज्जमानया यस्य स्थातुमीक्षापथे मुया विमोहिता विकथन्ते ममाहमिति दुर्धियः द्रव्यं कर्म च कालश्च स्वभावो जीव एव च वासुदेवात्परो ब्रह्मन् न चान्योऽर्थोऽस्ति तत्त्वतः नारायणपरा वेदा देवा नारायणाङ्गजाः नारायणपरा लोका नारायणपरामखाः नारायणपरो योगो नारायण परम तपः नारायण परम ज्ञानम नारायण परागतिः तस्यापि दृष्टुरीशस्य कूटस्थस्याखिलात्मनः सृज्यं सृजामि सृष्टोह मीक्षयैवाभिचोदितः सत्त्वं रजस्तम इति निर्गुणस्य गुणास्त्रयः स्थितिसर्गनिरोधेषु गृहीता मायया विभोः कार्यकारणकर्तृत्वे द्रव्यज्ञानक्रियाश्रयाः बध्नन्ति नित्यदा मुक्तं मायिनं पुरुषं गुणाः स एष भगवान् लिङ्गैस्त्रिभिरेभिरधोक्षजः स्वलक्षितगतिर्ब्रह्मन् सर्वेषां मम चेश्वरः कालं कर्म स्वभावं च मायेषो मायया स्वया आत्मन् यदृच्छया प्राप्तं बिबुभूषुरुपाददे कालाद्गुणव्यतिकरः परिणामस्वभावतः कर्मणो जन्म महतः पुरुषाधिष्ठितादभूत् महतस्तु विकुर्वाणाद्रजः सत्त्वोपबृंहितात् तमः प्रधानस्त्वभवत् द्रव्यज्ञानक्रियात्मकः सोऽहङ्कार इति प्रोक्तो विकुर्वन् समभूत्त्रिधा वैकारिकस्तेजसश्च तामसश्चेति यद्भिदा द्रव्यशक्तिः क्रियाशक्तिर्ज्ञानशक्तिरिति प्रभो तामसादपि भूतादेर्विकुर्वाणादभून्नभः तस्य मात्रा गुणशब्दो लिंगं यदृष्टिदृश्ययोः नभसोऽथ विकुर्वाणादभूत्स्पर्शगुणो निलः परान्वयाच्छब्दवांश्च प्राण ओजस्सहो बलं वायोरपि विकुर्वाणात् कालकर्मस्वभावतः उदपद्यत तेजो वै रूपवत्स्पर्शशब्दवत् तेजसस्तु विकुर्वाणा दासीदम्भोरसात्मकम् रूपवत्स्पर्शवच्चाम्भो घोषवच्च परान्वयात् विशेषस्तु विकुर्वाणा दम्भसो गन्धवानभूत् परान्वयाद्रसस्पर्श शब्दरूपगुणान्वितः वैकारिकान्मनोजज्ञे देवा वैकारिकादश दिग्वातार्कप्रचेतोऽश्वी बह्नीन्द्रोपेन्द्रमित्रकाः तैजसात्तु विकुर्वाणादिन्द्रियाणि दशाभवन् ज्ञानशक्तिः क्रियाशक्तिर्बुद्धिः प्राणश्च तैजसौ श्रोत्रं त्वघ्राणदृग्जिह्वा वाग्दोर्मेढ्राङ्घ्रिपायवः यदैते सङ्गताभावा भूतेन्द्रियमनोगुणाः यदायतननिर्माणे नशे कुर्ब्रह्मवित्तमम्
तदा संहत्य चान्योन्यं भगवच्छक्तिचोदिताः सदसत्त्वमुपादाय चोभयं ससृजुर्ह्यदः वर्षपूगसहस्रान्ते तदण्डमुदकेशयं कालकर्मस्वभावस्थो जीवो जीवमजीवयत्। स एव पुरुषस्तस्मादण्डं निर्भिद्य निर्गतः सहस्रोर्वङ्घ्रिवाव्वक्षः सहस्राननशीर्षवान् यस्येहावयवैर्लोकान् कल्पयन्ति मनीषिणः कट्यादिभिरधः सप्त सप्तोर्ध्वं जघनादिभिः पुरुषस्य मुखं ब्रह्म क्षत्रमेतस्य बाहवः ऊर्वोर्वैश्यो भगवतः पद्भ्यां शूद्रोऽभ्यजायत भूर्लोकः कल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः हृदा स्वर्लोक उरसा महर्लोको महात्मनः ग्रीवायां जनलोकश्च तपोलोकः स्तनद्वयात् मूर्धभिः सत्यलोकस्तु ब्रह्मलोकः सनातनः तत्कट्यां चातलं क्लृप्तमूरुभ्यां वितलं विभोः जानुभ्यां सुतलं शुद्धं जङ्घाभ्यां तु तलातलम् महातलं तु गुल्फाभ्यां प्रपदाभ्यां रसातलं पातालं पादतलत इति लोकमयः पुमान् भूर्लोकः कल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः स्वर्लोकः कल्पितो मूर्धना इति वा लोककल्पना। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे पञ्चमोऽध्यायः।